गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गणपतये नमः। नमः शान्ताय दिव्याय सत्यधर्मस्वरूपिणे स्वानन्दामृततृप्ताय श्रीधराय नमो नमः। गुरवे नमः। गणपतये नमः। ॐ नादशब्दमयीं घण्टां सर्वविघ्नापहारिणीं पूजयेदस्त्रमन्त्रेण देवस्य प्रीतिकारणात् आगमार्थं देवानां गमनार्थं तु रक्षसाम् आदौ घण्टारवं देवताह्वानलक्षणम् एष रक्षो हरश्रीमान् सर्वास्रविनाशनः। अनेन घण्टामभ्यर्चां वादयिता मनोहरां देहो देवालयः प्रोक्तो देवो जीवः सदाशिवः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत्। अतः भूशुद्ध्यर्थं यागभूमिं गन्धादिरर्चे जपेत्। वराहर्षिः देवी गायत्री छन्दः भूदेवी देवता लां बीजं लीं शक्तिः लुं कीलकं मम देवतार्चनाधिकारसिद्ध्यर्थे जपे विनियोगः। लां हृदयाय नमः, लीं शिरसे स्वाहा, लुं शिखाय वषट्, लैं कवचाय हुं, लं नेत्रत्रयाय वषट्, लः अस्त्राय फट्। ॐ विष्णुशक्तिसमुत्पन्ने शङ्कवर्णे महीतले अनेकरत्नसम्पन्ने भूमिदेवी नमोऽस्तुते। अपसर्पन्तु ते भूता ये भूता भूसंस्थिताः ये भूता विघ्नकर्तारस्तेन शन्तु शिवाज्ञा। भूता निराक्षसा वापि च तिष्ठन्ति केचन ते सर्वेऽप्यपगच्छन्तु देवपूजां करोम्यहम्। अपक्रामन्तु भूताद्या सर्वे ते भूमिदारकाः सर्वेषामविरोधेन पूजाकर्म समारभेत्। उत्पतन्ति महाभूतां पृथिव्यन्तर्वासिनः पृथ्वी त्वया धृता लोका देवी त्वं शृणाधृता त्वं च धारय मां देवी पवित्रं कुरु चासनं। तं पृथिव्ये नमः, विमलासनाय नमः, कमलासनाय नमः, मध्यासनाय नमः, मध्ये ब्रह्मसुखासनाय नमः, अनन्ताय नमः, कूर्माय नमः, वराहाय नमः, पृथिव्ये नमः। एभिर्मन्त्रैः माया बीजन आसने च उपविशेत्। ऊर्ध्वकेशि विरूपाक्षि मांसशोणितवक्षिणि तिष्ठ देवी शिखाबन्धे चामुण्डे परायते। अहिर्वदंशी तीक्ष्णोष्ठमाकाय कल्पानुरूपम भैरवाय नमस्तुभ्यं अनुज्ञां दातुमर्हसि। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वमङ्गलदातारो पार्वती परमेश्वरो गणेशस्कन्दसंयुक्तं वन्दे वाञ्छितसिद्धये। यः शिवो नाम रूपाभ्यां या देवीं सर्वमङ्गला तयो संस्मरणात् पुंसां सर्वतो जयमङ्गलं। तदेव लग्नं सुधनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते त्र्येकं स्मरामि। श्रीलक्ष्मीनारायणाभ्यां नमः, श्रीउमामहेश्वराभ्यां नमः, श्रीवाणीहिरण्यगर्भाभ्यां नमः, श्रीसीतारामाभ्यां नमः, शचीपुरन्दराभ्यां नमः, अरुन्धतिवसिष्ठाभ्यां नमः। ॐ दुं दुर्गायै नमः, ॐ गं गणपतये नमः, ॐ क्षेत्रपादाय नमः, ॐ वास्तुपुरुषाय नमः, ॐ मातृभ्यो नमः, ॐ पितृभ्यो नमः, ॐ गुरुभ्यो नमः, ॐ आचार्येभ्यो नमः, ॐ इष्टदेवताभ्यो नमः, ॐ कुलदेवताभ्यो नमः, ॐ ग्रामादिदेवताभ्यो नमः, ॐ सर्वेभ्यो देवेभ्यो नमः, ॐ सर्वाभ्यो देवताभ्यो नमः, ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः, ॐ श्रीमद्भगवद्बोधायन आचार्येभ्यो नमः। पूजा प्रारम्भकालः सुमुहूर्तमस्त्विति भवन्तो अभवन्तु। पूजा प्रारम्भकालः सुमुहूर्तो अस्तु। ॐ भगवतो महापुरुषस्य विष्णोः विष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीहरेः श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतखण्डे भारतवर्षे महामेरोः दक्षिणे पार्श्वे श्रीमद्गोदावर्याः शुभदक्षिणे तीरे श्रीरामक्षेत्रे सह्यपर्वते शालिवाहनशिखाब्दे अस्मिन् वर्तमानकालनाम व्यवहारिके विश्वावसनाम संवत्सरस्य उत्तरायणे ज्येष्ठमासे शुक्ले पक्षे अद्य एकादश्यां तिथौ वासरः भार्गवप्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां पुण्यायां पुण्यकाले महापुण्य शुभतिथौ तस्य यजमानस्य कुत्ससगोत्रोद्भवस्य प्रणव कुमार सुबोध शुक्ला नामधेयस्य। कलभावसगोत्रोद्भवस्य जयसुधा जोश्यां नामधेयस्य कलभावसगोत्रोद्भवस्य जयसुधा जोश्यां नामधेयस्य अलिम्बान् गोत्रोद्भवस्य अत्रिगोत्रोद्भवस्य अजय वसंतराव बंसोड नामधेयस्य उपमन्युगोत्रोद्भवस्य गोपीनाथ जानी नामधेयस्य उपमन्युगोत्रोद्भवस्य हिमाल जन्नी नामधेयस्य उपमन्युगोत्रोद्भवस्य सुचक झनी नामधेयस्य वसिष्ठगोत्रोद्भवस्य धन आरती सोनी नामधेयस्य वसिष्ठगोत्रोद्भवस्य सहराना मेण्डोन् नामधेयस्य वसिष्ठगोत्रोद्भवस्य चैतन्या सुवर्णा नामधेयस्य काश्यपगोत्रोद्भवस्य अम्बा सुवर्णा नामधेयस्य अत्रिगोत्रोद्भवस्य तमाल्लच्युतदास नामधेयस्य कश्यपगोत्रोद्भवस्य रजाक्त गोसावी नामधेयस्य वत्सगोत्रोद्भवस्य नारायण गोपालकृष्ण कामत नामधेयस्य चौराडिया गोत्रोद्भवस्य आकाश जैन नामधेयस्य शाण्डिल्य गोत्रोद्भवस्य धनंजय नामधेयस्य काश्यपगोत्रोद्भवस्य हर्षदास नामधेयस्य काश्यपगोत्रोद्भवस्य ईशान दास नामधेयस्य काश्यपगोत्रोद्भवस्य संतोष दास नामधेयस्य काश्यपगोत्रोद्भवस्य शकुंतला दास नामधेयस्य काश्यपगोत्रोद्भवस्य दिलीप शर्मा नामधेयस्य भारद्वाज गोत्रोद्भवस्य सावित्री शर्मा नामधेयस्य काश्यपगोत्रोद्भवस्य वसुदेव कृष्ण शर्मा नामधेयस्य काश्यपगोत्रोद्भवस्य शाण्डिल्य गोत्रोद्भवस्य परवीन शर्मा नामधेयस्य काश्यपगोत्रोद्भवस्य रीना शर्मा नामधेयस्य काश्यपगोत्रोद्भवस्य मिनीश पटेल नामधेयस्य शिवगोत्रोद्भवस्य हेमंत देवनाथ नामधेयस्य काश्यपगोत्रोद्भवस्य ऋषव तेजूजा नामधेयस्य काश्यपगोत्रोद्भवस्य अन्नपूर्णा बर्बोरा नामधेयस्य अयोध्यवासी सुनर काश्यपगोत्रोद्भवस्य निशांत रंजन वर्मा नामधेयस्य शिवगोत्रोद्भवस्य सुरेश मोहन नामधेयस्य भारद्वाज गोत्रोद्भवस्य श्वेता नामधेयस्य कौंडिन्य गोत्रोद्भवस्य विनायक शास्त्री नामधेयस्य कौंडिन्य गोत्रोद्भवस्य अपर्णा शास्त्री नामधेयस्य कौंडिन्य गोत्रोद्भवस्य प्रमथ शास्त्री नामधेयस्य काश्यपगोत्रोद्भवस्य मनीष कुमार वर्मा नामधेयस्य काश्यपगोत्रोद्भवस्य प्राची श्रीवास्तव नामधेयस्य बंसाल गोत्रोद्भवस्य श्रीकांत कमलेश अनुष्का नामधेयस्य शाण्डिल्य गोत्रोद्भवस्य इप्सिता चक्रवर्ती नामधेयस्य भारद्वाज गोत्रोद्भवस्य स्वराज सिंह जसवंत सिंह पाटिल नामधेयस्य काश्यपगोत्रोद्भवस्य आदित्य सचदेव नामधेयस्य काश्यपगोत्रोद्भवस्य नमीश सचदेव नामधेयस्य काश्यपगोत्रोद्भवस्य नीतू कोसला नामधेयस्य काश्यपगोत्रोद्भवस्य ईशु सचदेव गुरगांव हरियाणा नामधेयस्य नागस्य गोत्रोद्भवस्य अविनाश बेहेरा अक्षय कुमार बेहेरा धाली बेहेरा नरेंद्र कुमार स्वायान नामधेयस्य नागल्ली गोत्रोद्भवस्य अक्षान रेड्डी नामधेयस्य भारद्वाज गोत्रोद्भवस्य मधुमिता पट्नायक नामधेयस्य काश्यपगोत्रोद्भवस्य अमित अरोरा नामधेयस्य काश्यपगोत्रोद्भवस्य मनमीत कौर नामधेयस्य काश्यपगोत्रोद्भवस्य विनय महापात्रा नामधेयस्य काश्यपगोत्रोद्भवस्य कुलबीर सिंह नामधेयस्य मौद्गिल गोत्रोद्भवस्य श्वेता जोशी नामधेयस्य नामगोत्रोद्भवस्य आल्फर्डो रोड्रिगस् अब्राम्स् नामधेयस्य त्रिगोत्रोद्भवस्य श्री महाडियो दत्तात्रेय कुरुकट्टे नामधेयस्य काश्यपगोत्रोद्भवस्य जमुना नामधेयस्य काश्यपगोत्रोद्भवस्य पेरैसामी नामधेयस्य काश्यपगोत्रोद्भवस्य पूर्वीका नामधेयस्य काश्यपगोत्रोद्भवस्य केएसवेल नामधेयस्य गर्गगोत्रोद्भवस्य मयांक जैन नामधेयस्य गर्गगोत्रोद्भवस्य मीनाक्षी नामधेयस्य अशोक नाम्याः रेणुल्लगोत्रोद्भवस्य श्रीनिवास रेड्डी तुम्माला नामधेयस्य रेणुल्लगोत्रोद्भवस्य सुजना रेड्डी तुम्माल नामधेयस्य एडुनल्लगोत्रोद्भवस्य स्नेहादेवी रेड्डी नामधेयस्य रेणुल्लगोत्रोद्भवस्य संजना रेड्डी तुम्मल्ला नामधेयस्य काश्यपगोत्रोद्भवस्य वरुण चिब्बर नामधेयस्य अस्य यजमानस्य। मिहिर्यान् गोत्रोद्भवस्य रोक्तिं बोर्डोलिया नामधेयस्य कलाभावस गोत्रोद्भवस्य जयसुधा जोश्यां नामधेयस्य कलाभावस गोत्रोद्भवस्य जयसुधा जोश्यां नामधेयस्य अलिम्मान् गोत्रोद्भवस्य सुभ्रता दास नामधेयस्य मौद्गिल्य गोत्रोद्भवस्य परामिता नामधेयस्य वत्स गोत्रोद्भवस्य नारायण गोपालकृष्ण कामत नामधेयस्य शाण्डिल्य गोत्रोद्भवस्य धनञ्जय नामधेयस्य काश्यप गोत्रोद्भवस्य फ्रांसिस विक्टोरिया नामधेयस्य काश्यप गोत्रोद्भवस्य फ्रांसिस विक्टोरिया नामधेयस्य काश्यप गोत्रोद्भवस्य हर्षदास नामधेयस्य काश्यप गोत्रोद्भवस्य राधा शर्मा नामधेयस्य काश्यप गोत्रोद्भवस्य अन्नपूर्णा नामधेयस्य काश्यप गोत्रोद्भवस्य विलासिनी देवी दासी नामधेयस्य काश्यप गोत्रोद्भवस्य अश्विन दास नामधेयस्य अनुराधा नक्षत्रे नवनीत अमृतराज नामधेयस्य भूर्यवारणा गोत्रोद्भवस्य महेश परशोत्तम दास स्वामी नामधेयस्य कौशिक गोत्रोद्भवस्य सुमुख अय्यंगार नामधेयस्य काश्यप गोत्रोद्भवस्य मनीष कुमार वर्मा नामधेयस्य काश्यप गोत्रोद्भवस्य जगदीश अय्यण्णा नामधेयस्य शाण्डिल्य गोत्रोद्भवस्य इप्सिता चक्रवर्ती नामधेयस्य भारद्वाज गोत्रोद्भवस्य स्वराज सिंह जसवंत सिंह पाटिल नामधेयस्य कौशिक गोत्रोद्भवस्य प्राची पतक नामधेयस्य ऊतकुल गोत्रोद्भवस्य शिवा नामधेयस्य नागस्य गोत्रोद्भवस्य अविनाश बेहरा नामधेयस्य काश्यप गोत्रोद्भवस्य सुनील विश्वास नामधेयस्य विष्णु गोत्रोद्भवस्य राजेश नामधेयस्य मौड्गिल्ल गोत्रोद्भवस्य श्वेता जोशी नामधेयस्य आल्फर्ड रोड्रिगस अब्राम्स नामधेयस्य चंद्रायन गोत्रोद्भवस्य शरत आलोक पांडे नामधेयस्य अत्रि गोत्रोद्भवस्य श्री पीयूष महाडिया कुरुकुट्टे नामधेयस्य वल्लुट्ल गोत्रोद्भवस्य रंगमनार नामधेयस्य काशीपल्ल गोत्रोद्भवस्य अपर्णा नामधेयस्य चरुकुन्नल गोत्रोद्भवस्य सत्या श्रीशा नामधेयस्य काश्यप गोत्रोद्भवस्य जमुना नामधेयस्य गर्ग गोत्रोद्भवस्य मयांक जैन नामधेयस्य गर्ग गोत्रोद्भवस्य मीनाक्षी नामधेयस्य गिरगौशी गोत्रोद्भवस्य राज्यलक्ष्मी मिश्रा नामधेयस्य काश्यप गोत्रोद्भवस्य वरुण चिब्बर नामधेयस्य। अस्य यजमानस्य शाण्डिल्य गोत्रोद्भवस्य विवेक विश्वास चित्तोडकर नामधेयस्य भारद्वाज गोत्रोद्भवस्य सरोजा रामानुजम नामधेयस्य भारद्वाज गोत्रोद्भवस्य नीरज मोहन नामधेयस्य भारद्वाज गोत्रोद्भवस्य रूपेश कुमार रॉय नामधेयस्य विपाल भाल पिंबाल गोत्रोद्भवस्य MVRK Apparao नामधेयस्य विपाल पाटपाल गोत्रोद्भवस्य पद्मश्री MV Padmashri नामधेयस्य विपाल पाटपाल गोत्रोद्भवस्य रितिका नामधेयस्य विपाल पाटपाल गोत्रोद्भवस्य कोनार्क नामधेयस्य विपाल पाटपाल गोत्रोद्भवस्य दीपक नाम्याः विपाल पाटपाल गोत्रोद्भवस्य प्रवलिका नाम्याः शाण्डिल्य गोत्रोद्भवस्य अमोल शिंदे नामधेयस्य शाण्डिल्य गोत्रोद्भवस्य शीतल शिंदे नामधेयस्य शाण्डिल्य गोत्रोद्भवस्य साईदीप शिंदे नामधेयस्य शाण्डिल्य गोत्रोद्भवस्य निधि शिंदे नामधेयस्य क्षत्रिय गोत्रोद्भवस्य धवल राजपूत नामधेयस्य क्षत्रिय गोत्रोद्भवस्य ममता वाला नाम्याः त्रय गोत्रोद्भवस्य इंदरराज नाम्याः पंगालन्न गोत्रोद्भवस्य शांताश्याम शेट्टी नामधेयस्य पंगालान गोत्रोद्भवस्य स्मिता तंबात नामधेयस्य काश्यप गोत्रोद्भवस्य संतोष बसुरंगन नामधेयस्य काश्यप गोत्रोद्भवस्य अनुपमा शेषाद्री नाम्याः कलिजयी गोत्रोद्भवस्य रिपुदमन सिंह वर्मा नामधेयस्य अत्रिगोत्रोद्भवस्य तमाल अच्युतदास नामधेयस्य मल्लेपूलगोत्रोद्भवस्य नागवेंकटलक्ष्मी नारायण दासरी नामधेयस्य मल्लेपूलगोत्रोद्भवस्य श्रीलक्ष्मी दासरी नामधेयस्य मल्लेपूलगोत्रोद्भवस्य हेमांजलि दासरी नामधेयस्य श्रीवत्स गोत्रोद्भवस्य श्रीनिवास दोरमराजो नामधेयस्य काश्यप गोत्रोद्भवस्य अभिषेक सरकार नामधेयस्य काश्यप गोत्रोद्भवस्य लता सरकार नामधेयस्य वशिष्ठ गोत्रोद्भवस्य श्रीनिवास नामधेयस्य वशिष्ठ गोत्रोद्भवस्य विशाली नामधेयस्य वशिष्ठ गोत्रोद्भवस्य अर्णव नामधेयस्य वशिष्ठ गोत्रोद्भवस्य आरुष नामधेयस्य भारद्वाज गोत्रोद्भवस्य मुकुंद श्रीनिवास चावरे नामधेयस्य नाम गोत्रोद्भवस्य नामदेव कलुरम वगैरह नामधेयस्य रेशमा नामडियो वगैरह नामधेयस्य साहिल नामडियो वगैरह नामधेयस्य स्वराज नामडियो वगैरह नामधेयस्य ग्रमाड गोत्रोद्भवस्य मिलिंद पूरण लोकारे नामधेयस्य ग्रमाड गोत्रोद्भवस्य कविता मिलिंद लोकारे नामधेयस्य ग्रमाड गोत्रोद्भवस्य वेंकटेश मिलिंद लोकारे नामधेयस्य ग्रमाड गोत्रोद्भवस्य निखिला वेंकटेश लोकारे नामधेयस्य ग्रमाडगोत्रोद्भवस्य ऋषिकेश मिलिंद लोकारे नामधेयस्य ग्रमाडगोत्रोद्भवस्य सुचेता ऋषिकेश लोकरे नामधेयस्य अलमान गोत्रोद्भवस्य रूमपल्ली दत्ता नामधेयस्य अलिमान गोत्रोद्भवस्य सोम सुब्रा दत्ता नामधेयस्य अलिमान गोत्रोद्भवस्य सुरभि दत्ता नामधेयस्य ग्रंथीशिला गोत्रोद्भवस्य मौर्य शेट्टी मुरारी शेट्टी गौतम कुमार नामधेयस्य ग्रंथिशिला गोत्रोद्भवस्य मुरारी शेट्टी वेंकट हिमांजा नामधेयस्य ग्रंथशिला गोत्रोद्भवस्य मुरारी शेट्टी लक्ष्मी युविका नामधेयस्य ग्रंथशिला गोत्रोद्भवस्य मुरारी शेट्टी रामराव नामधेयस्य भरद्वाजं गोत्रोद्भवस्य नारायण स्वामी नामधेयस्य भरद्वाजं गोत्रोद्भवस्य केपी राजलक्ष्मी नामधेयस्य भरद्वाजं गोत्रोद्भवस्य नंदिनी नामधेयस्य भारद्वाजं गोत्रोद्भवस्य विघ्नेश नामधेयस्य श्रीवत्स गोत्रोद्भवस्य भावना नामधेयस्य अंगीरा गोत्रोद्भवस्य पुनीता शर्मा नामधेयस्य अंगीरा गोत्रोद्भवस्य पुनीता शर्मा नामधेयस्य अंगीरा गोत्रोद्भवस्य ध्रुव शर्मा नामधेयस्य अंगीरा गोत्रोद्भवस्य प्रणीता शर्मा नामधेयस्य चंबुलिगेश्वर गोत्रोद्भवस्य कोमारपल्लें वंशी कृष्ण नामधेयस्य चंबुलिगेश्वर गोत्रोद्भवस्य कोमारपल्लें बालत्रिवेणी नामधेयस्य चंबुलिंगेश्वर गोत्रोद्भवस्य कोमारपल्लें गणेशक सहस्र नामधेयस्य श्रीवत्स गोत्रोद्भवस्य सुचित्रा ईश्वर बहनोटा नामधेयस्य श्रीवत्स गोत्रोद्भवस्य ऐश्वर्या रमणजी बोहनाट गोत्रोद्भव नामधेयस्य केसी देवराजन नामधेयस्य मिथुनकुल गोत्रोद्भवस्य सर्वशेट्टी जितेंद्र प्रसाद नामधेयस्य मिथुनकुल गोत्रोद्भवस्य सर्वशेट्टी जयश्री प्रसाद नामधेयस्य मिथुनकुल गोत्रोद्भवस्य सर्वशेट्टी साई तरुण नामधेयस्य मिथुनकुल गोत्रोद्भवस्य सर्वशेट्टी साई वरुण नामधेयस्य गोपाल गोत्रोद्भवस्य कृतिका स्टालिन कुमार नामधेयस्य त्रिगोत्रोद्भवस्य उत्तम सल्वी नामधेयस्य गोपाल गोत्रोद्भवस्य श्रीधर स्टालिन कुमार नामधेयस्य गोपाल गोत्रोद्भवस्य शांति स्टालिन कुमार नामधेयस्य कौशिक गोत्रोद्भवस्य शरभनी दियोद्रे नामधेयस्य कणव गोत्रोद्भवस्य विकास शर्मा नामधेयस्य कणव गोत्रोद्भवस्य पूर्णिमा शर्मा नामधेयस्य कणव गोत्रोद्भवस्य ओजस्वी शर्मा नामधेयस्य कणव गोत्रोद्भवस्य अंजिता शर्मा नामधेयस्य सांद्रकट्टे गोत्रोद्भवस्य प्रदीप रेड्डी नामधेयस्य सांद्रकट्टे गोत्रोद्भवस्य सिंधुप्रिया नामधेयस्य सांद्रकट्टे गोत्रोद्भवस्य वेंकटनारायण रेड्डी नामधेयस्य सांद्रकट्टे गोत्रोद्भवस्य भाग्यलक्ष्मी नामधेयस्य सांद्रकट्टे नामधेयस्य सांद्रकट्टे गोत्रोद्भवस्य मिहिरा नामधेयस्य सांद्रकट्टे गोत्रोद्भवस्य नित्यानाम्याः रचेर्ला गोत्रोद्भवस्य चेंचु लक्ष्मण नामधेयस्य रचेर्ला गोत्रोद्भवस्य सांटी नामधेयस्य रचेर्ला गोत्रोद्भवस्य नागशौर्या नामधेयस्य रचेर्ला गोत्रोद्भवस्य नेहश्री नामधेयस्य विष्णु गोत्रोद्भवस्य षण्मुख आनंद नामधेयस्य विष्णु गोत्रोद्भवस्य भानुमती आनंद नामधेयस्य विष्णु गोत्रोद्भवस्य तेजश्री आनंद नामधेयस्य विष्णु गोत्रोद्भवस्य रुद्र आनंद नामधेयस्य वडाला गोत्रोद्भवस्य शिवकुमार नामधेयस्य वडूला गोत्रोद्भवस्य अनुज नामधेयस्य वडूला गोत्रोद्भवस्य ऐश्वर्या नामधेयस्य वडूला गोत्रोद्भवस्य शुभश्री नामधेयस्य वडूला गोत्रोद्भवस्य एरिक नामधेयस्य वडूला गोत्रोद्भवस्य वीर नामधेयस्य काश्यप गोत्रोद्भवस्य ध्रुवा करुणाकर नामधेयस्य सुंदर श्री गोत्रोद्भवस्य वनिका नामधेयस्य भारद्वाज गोत्रोद्भवस्य श्वेता दीपक नाम शर्मा नामधेयस्य भारद्वाज गोत्रोद्भवस्य श्वेता दीपक शर्मा नामधेयस्य भारद्वाज गोत्रोद्भवस्य रुद्रांश दीपक शर्मा नामधेयस्य भारद्वाज गोत्रोद्भवस्य वरुणिका दीपक शर्मा नामधेयस्य काश्यप गोत्रोद्भवस्य पौल सेल्विन नामधेयस्य काश्यप गोत्रोद्भवस्य जोन्सी नामधेयस्य काश्यप गोत्रोद्भवस्य सेलीना नामधेयस्य काश्यप गोत्रोद्भवस्य लीमा नामधेयस्य काश्यप गोत्रोद्भवस्य एस्तर नामधेयस्य काश्यप वशिष्ठ ऋषिगोत्रोद्भवस्य श्रीनिवास राव नामधेयस्य वशिष्ठ ऋषिगोत्रोद्भवस्य पुष्पलता नामधेयस्य वशिष्ठ ऋषिगोत्रोद्भवस्य कीर्ति नामधेयस्य वशिष्ठ ऋषिगोत्रोद्भवस्य ऋषिता नामधेयस्य भारद्वाज गोत्रोद्भवस्य भाष्यम नामधेयस्य भारद्वाज गोत्रोद्भवस्य कमला नामधेयस्य भारद्वाज गोत्रोद्भवस्य वैकुंठ नामधेयस्य भारद्वाज गोत्रोद्भवस्य सुपर्णा नामधेयस्य भारद्वाज गोत्रोद्भवस्य ध्रुवा नामधेयस्य घटौडा गोत्रोद्भवस्य परमज्योत कौर नामधेयस्य भारद्वाज गोत्रोद्भवस्य केशव आनंद मिश्रा नामधेयस्य भारद्वाज गोत्रोद्भवस्य श्रियांका प्रियम नामधेयस्य भारद्वाज गोत्रोद्भवस्य शिवानंद मिश्रा नामधेयस्य भारद्वाज गोत्रोद्भवस्य ब्रह्मानंद मिश्रा नामधेयस्य भारद्वाज गोत्रोद्भवस्य रघुनाथ मिश्रा नामधेयस्य भारद्वाज गोत्रोद्भवस्य ज्योत्स्ना राणी मिश्रा नामधेयस्य मौद्गिल्य गोत्रोद्भवस्य। रामशेषो नाम देस्य मौद्गल्य गोत्रोद्भवस्य विद्याराणी नाम देस्य मौद्गल्य गोत्रोद्भवस्य वर्षिणी नाम देस्य मौद्गल्य गोत्रोद्भवस्य अनिरुद्ध नाम देस्य मौद्गल्य गोत्रोद्भवस्य PVSS Sharma नाम देस्य मौद्गल्य गोत्रोद्भवस्य कृष्णवेणी नाम देस्य षडमर्शन गोत्रोद्भवस्य सीता संपत् नारायण नाम देस्य षडमर्शन गोत्रोद्भवस्य संपत् नारायण नाम देस्य षडमर्शन गोत्रोद्भवस्य अभिषेक संपत् नाम देस्य षडमर्शन गोत्रोद्भवस्य कौंडिन्य गोत्र पवित्रा संपत् नाम देस्य भारद्वाज गोत्रोद्भवस्य सेतु भाई नाम देस्य आत्रेयस गोत्रोद्भवस्य राधा जयराम नाम देस्य आत्रेयस गोत्रोद्भवस्य चेतन नाम देस्य आत्रेयस गोत्रोद्भवस्य प्रिया नाम देस्य सुरेशोरी गोत्रोद्भवस्य डोन सेन नाम देस्य सुरेश्वरी गोत्रोद्भवस्य राखी सेन नाम देस्य शिव गोत्रोद्भवस्य शंकर नारायण नाम देस्य शिव गोत्रोद्भवस्य गोतै प्रिया नाम देस्य शिव गोत्रोद्भवस्य शक्ति स्वरूपन नाम देस्य शिव गोत्रोद्भवस्य कार्तिक श्रीरामन नाम देस्य नैध्रुव काश्यप गोत्रोद्भवस्य कृष्णा अय्यर नाम देस्य नैध्रुव काश्यप गोत्रोद्भवस्य उमा कृष्णन नाम देस्य नैध्रुव काश्यप गोत्रोद्भवस्य वेंकटराम कृष्णन नाम देस्य नैध्रुव काश्यप गोत्रोद्भवस्य जानव वेंकटराम नाम देस्य कौंडिन्य गोत्रोद्भवस्य विजय कुमार नाम देस्य कौंडिन्य गोत्रोद्भवस्य माधवी नाम देस्य कौंडिन्य गोत्रोद्भवस्य श्रीचंद्रा नाम देस्य कौंडिन्य गोत्रोद्भवस्य श्रीचरण नाम देस्य कौंडिन्य गोत्रोद्भवस्य वेंकटनारायण नाम देस्य चिलुक गोत्रोद्भवस्य वेंकटम्मा नाम्याः चिलक गोत्रोद्भवस्य गोवर्धन नाम देस्य चिलक गोत्रोद्भवस्य राजेश्वरी नाम्याः चिलक गोत्रोद्भवस्य साई प्रसाद नाम्याः चिलक गोत्रोद्भवस्य साई मनोहर नाम्याः चिलक गोत्रोद्भवस्य विधात्री नाम्याः विष्णु गोत्रोद्भवस्य संतोष कुमार नाम्याः काश्यप गोत्रोद्भवस्य पौल सेल्विन नाम्याः काश्यप गोत्रोद्भवस्य जोन्सी नाम्याः काश्यप गोत्रोद्भवस्य सेलीना नाम्याः काश्यप गोत्रोद्भवस्य लीमा नाम्याः काश्यप गोत्रोद्भवस्य यस्तर नाम्याः काश्यप गोत्रोद्भवस्य आल्विन नाम्याः भारद्वाज गोत्रोद्भवस्य ऋषिकेश मिश्रा नाम्याः भारद्वाज गोत्रोद्भवस्य लोरेन करेन मिश्रा नाम्याः भारद्वाज गोत्रोद्भवस्य अलीना मिश्रा नाम्याः पुनर्तम गोत्रोद्भवस्य अभिरामी राजो नाम्याः काश्यप गोत्रोद्भवस्य जयराज नाम्याः काश्यप गोत्रोद्भवस्य पद्मप्रिया नाम्याः काश्यप गोत्रोद्भवस्य हरिप्रकाश नाम्याः काश्यप गोत्रोद्भवस्य सोनाली बसु नाम्याः विश्वामित्र गोत्रोद्भवस्य श्रीधर नाम्याः विश्वामित्र गोत्रोद्भवस्य पूजा नाम्याः विश्वामित्र गोत्रोद्भवस्य अनिका नाम्याः विश्वामित्र गोत्रोद्भवस्य स्वर्णलता नाम्याः भारद्वाज गोत्रोद्भवस्य श्रीनिवासन नाम्याः भारद्वाज गोत्रोद्भवस्य नारायणी नाम्याः भारद्वाज गोत्रोद्भवस्य रामप्रसाद तिरुमलै नाम्याः भारद्वाज गोत्रोद्भवस्य श्री वैष्णव संपत् कुमार नाम्याः श्री साई स्नेहा संस्थे नाम्याः धनंजय गोत्रोद्भवस्य BNSVCK भंगराजु नाम्याः धनंजय गोत्रोद्भवस्य भूपतिराजु सुजी सौजन्या नाम्याः धनंजय गोत्रोद्भवस्य भूपतिराजु विजय भास्कर राजु नाम्याः धनंजय गोत्रोद्भवस्य भूपतिराजु कुशाल राजु नाम्याः धनंजय गोत्रोद्भवस्य भूपतिराजु सूर्यनारायण राजु नाम्याः धनंजय गोत्रोद्भवस्य भूपतिराजु विजयलक्ष्मी नाम्याः रघुकुल गोत्रोद्भवस्य संतानं धनराज नाम्याः काश्यप गोत्रोद्भवस्य अनुराधा नाम्याः काश्यप गोत्रोद्भवस्य अभिद्या नाम्याः भारद्वाज गोत्रोद्भवस्य सुमद्रुला साई सुशांत नाम्याः भारद्वाज गोत्रोद्भवस्य सुमद्रुला साई सूरिबाबू नाम्याः मैत्रा वरुणस गोत्रोद्भवस्य धूबागुंटा वेंकटेश्वर राव नाम्याः मैत्रावरुणस गोत्रोद्भवस्य धूपगुंटा महालक्ष्मी नाम्याः मैत्रावरुणस गोत्रोद्भवस्य रघुवीर नाम्याः मैत्रावरुणस गोत्रोद्भवस्य आशुतोष नाम्याः अच्युत गोत्रोद्भवस्य पूज्य तारामा नाम्याः कौंडिन्य गोत्रोद्भवस्य पार्थसारथी नाम्याः कौंडिन्य गोत्रोद्भवस्य सुलोचना नाम्याः कौंडिन्य गोत्रोद्भवस्य श्रीविद्या नाम्याः आत्रेय गोत्रोद्भवस्य निवेदिता नाम्याः नैदृकाश्यप गोत्रोद्भवस्य चित्रा सौंदर्यराजन नाम्याः काश्यप गोत्रोद्भवस्य गायत्री मरार नाम्याः कौशिक गोत्रोद्भवस्य पार्वती चंद्रन नाम्याः मौद्गल्य गोत्रोद्भवस्य पवनो पुलिगड्डे नाम्याः आत्रेयस गोत्रोद्भवस्य गारिपट्टी राघव नाम्याः काश्यप गोत्रोद्भवस्य सतीश बेलवाड़ी नाम्याः काश्यप गोत्रोद्भवस्य शशिकला सतीश नाम्याः काश्यप गोत्रोद्भवस्य मुकुंद बेलवाड़ी नाम्याः काश्यप गोत्रोद्भवस्य विष्णु बेलवाड़ी नाम्याः जिलकर गोत्रोद्भवस्य बाबू चिन्नस्वामी नाम्याः जिलकर गोत्रोद्भवस्य हेमलता बाबू नाम्याः जिलकर गोत्रोद्भवस्य अरविंदाक्षण बाबू नाम्या जलकरगोत्रोद्भवस्य सुदर्शन बाबू नाम्या जलकरगोत्रोद्भवस्य कपिला कंदस्वामी नाम्या जलकरगोत्रोद्भवस्य वेदांतरविंद नाम्या काश्यपगोत्रोद्भवस्य प्रफुल्ल संजय परेले नाम्या काश्यपगोत्रोद्भवस्य गायत्री परेले नाम्या काश्यपगोत्रोद्भवस्य स्वरा परेले नाम्या काश्यपगोत्रोद्भवस्य संजय पराले नाम्याः कौशिकगोत्रोद्भवस्य श्रीराम संपत् नाम्या कौशिकगोत्रोद्भवस्य हरिणी मुरलीधरन नाम्या कौशिकगोत्रोद्भवस्य निशा श्रीराम नाम्या कौशिकगोत्रोद्भवस्य विभा श्रीराम नाम्याः शिवगोत्रोद्भवस्य कार्तिकेयन नाम्या शिवगोत्रोद्भवस्य वर्षा पवार नाम्या शिवगोत्रोद्भवस्य श्रियांश कार्तिकेयन नाम्या शिवगोत्रोद्भवस्य यादवी कार्तिकेयन नाम्याः कुडिविलांगी महागोत्रम उषा शंकरन नाम्याः कुडिविलंगी महागोत्रम गुरुप्रशांत नाम्याः कुडिविलंगी महागोत्रम शंकर नाम्याः श्रीवत्सगोत्रोद्भवस्य जयश्री नाम्याः श्रीवत्सगोत्रोद्भवस्य रामचंद्रन नाम्याः श्रीवत्सगोत्रोद्भवस्य कौस्तुभ नाम्याः श्रीवत्सगोत्रोद्भवस्य जयतीर्थन नाम्याः श्रीवत्सगोत्रोद्भवस्य सुभाषिणी नाम्याः श्रीवत्सगोत्रोद्भवस्य प्रहलाद नाम्याः अत्रिकुरार्न गोत्रोद्भवस्य रवीन्द्रन राजगोपाल नाम्याः अत्रिकुरार गोत्रोद्भवस्य भुवन रवीन्द्रन नाम्याः अत्रिकुरार गोत्रोद्भवस्य अग्निट अरविंद्रन नाम्याः विशाखं गोत्रोद्भवस्य दिव्या नाम्याः जमदग्नि गोत्रोद्भवस्य लक्ष्मीनारायण नाम्याः चिलुकनूरि गोत्रोद्भवस्य शिवरामकृष्ण रेड्डी गुज्जुला नाम्याः चिलुकनरी गोत्रोद्भवस्य निवेदिता चमुकुरा नाम्याः चिलुकनरी गोत्रोद्भवस्य अभिराम रेड्डी गुज्जुला नाम्याः चिलुकनरी गोत्रोद्भवस्य लक्ष्मी गुज्जुला नाम्याः अरुत्ल गोत्रोद्भवस्य चमकूर वेंकट शशिधर रेड्डी नाम्याः हरिसल गोत्रोद्भवस्य गद्दम नवीन नाम चंद्ररेड्डी नाम्याः कुश्यपगोत्रोद्भवस्य धनेश्वर दुरारे नाम्याः शिवगोत्रोद्भवस्य पुट्टु वेंकट रमणमूर्ति नाम्याः विजयानंद रेड्डी आशा रेड्डी नाम्याः नंदिनी रेड्डी सोहन गोपाल रेड्डी नाम्याः शिवगोत्रोद्भवस्य रेवती नक्षत्रे मीनराशो चैतन्यराजो नाम्याः शिवगोत्रोद्भवस्य पूर्वाषाढ़ा नक्षत्रे धनुर्राशो जाते भुवनेश्वरी नाम्याः शिवगोत्रोद्भवस्य वैशाखा नक्षत्रे तुलाराशो शिवगोत्र ज्येष्ठा नक्षत्रे तुष्यांत नाम्याः ज्येष्ठा नक्षत्रे वृश्चिकराशो युक्ता श्री नाम्याः शिवगोत्रोद्भवस्य विष्णुगोत्रोद्भवस्य पूर्वाषाढ़ा नक्षत्रे भारती नाम्याः शिवगोत्रोद्भवस्य विष्णुगोत्रोद्भवस्य मृगशिरा नक्षत्रे मिथुनराशो कार्तिक नाम्याः उपमन्युगोत्रोद्भवस्य हर्षवर्धन गौतम नाम्याः उपमन्युगोत्रोद्भवस्य जयंती नाम्याः उपमन्युगोत्रोद्भवस्य अद्वैता नाम्याः उपमन्युगोत्रोद्भवस्य गौतमनाथ नाम्याः उपमन्युगोत्रोद्भवस्य वसंतकुमारी नाम्याः गौतमगोत्रोद्भवस्य मयांक भारती नाम्याः वसिष्ठगोत्रोद्भवस्य अजय भट्टा नाम्याः वसिष्ठगोत्रोद्भवस्य सुषमा नाम्याः वसिष्ठगोत्रोद्भवस्य रिद्धिका भट्ट नाम्याः मुद्दुतुंगाराम गोत्रोद्भवस्य श्रीलता नाम्याः मुद्दुतुंगाराम गोत्रोद्भवस्य वंशीधर रेड्डी नाम्याः मुद्दुतुंगाराम गोत्रोद्भवस्य पावन साई रेड्डी नाम्याः मुद्दुतुंगाराम गोत्रोद्भवस्य नागरत्नम नाम्याः विष्णुगोत्रोद्भवस्य श्रीहर्ष नाम्याः विष्णुगोत्रोद्भवस्य बिंदुश्री नाम्याः कौंडिन्य गोत्रोद्भवस्य प्रिया नाम्याः कौंडिन्य गोत्रोद्भवस्य बालाजी नाम्याः काश्यप गोत्रोद्भवस्य देवप्रसाद चक्रवर्ती नाम्याः काश्यप गोत्रोद्भवस्य रुक्मांगदम नाम्याः काश्यप गोत्रोद्भवस्य पद्मा नाम्याः काश्यप गोत्रोद्भवस्य हेममालिनी नाम्याः काश्यप गोत्रोद्भवस्य आध्या नाम्याः काश्यप गोत्रोद्भवस्य आदित्या नाम्याः अनंतकुल गोत्रोद्भवस्य चामर्ती मुरलीधर नाम्याः अनंतकुलगोत्रोद्भवस्य चामर्ती साई कामेश नाम्याः अनंतकुलगोत्रोद्भवस्य अनिला नाम्याः काश्यपगोत्रोद्भवस्य युग्मा हर्षा पटेल नाम्याः काश्यपगोत्रोद्भवस्य रामा राजीव सर्वदे नाम्याः हरितसगोत्रोद्भवस्य अश्वर्थ गोरांट्ला नाम्याः हरितसगोत्रोद्भवस्य अनिता नैषाडम नाम्याः हरितसगोत्रोद्भवस्य भार्गवर्षिल नाम्याः हरितसगोत्रोद्भवस्य रश्मिल गोरांट्ला नाम्याः शिवगोत्रोद्भवस्य शिवशंकर नाम्याः शिवगोत्रोद्भवस्य साईराम शंकर नाम्याः शिवगोत्रोद्भवस्य साई रोशनी नाम्याः शिवगोत्रोद्भवस्य सेंथिल कुमार नाम्याः हरितसगोत्रोद्भवस्य लक्ष्मणराव शर्मा नाम्याः हरितसगोत्रोद्भवस्य कामेश्वरराव शर्मा नाम्याः हरितसगोत्रोद्भवस्य ललिता माधवी लता नाम्याः हरितसगोत्रोद्भवस्य शारदा अनुष्का नाम्याः हरितसगोत्रोद्भवस्य साई प्रियंका नाम्याः हरितसगोत्रोद्भवस्य कामेश्वरी नाम्याः। चरुकुपालगोत्रोद्भवस्य श्रीनाथ रेड्डी एड्डुला नाम्या चरुकुपालगोत्रोद्भवस्य रेणुका रेड्डी नाम्या काश्यपगोत्रोद्भवस्य नम्रता दासवाणी नाम्या काश्यपगोत्रोद्भवस्य वीणा कुशीराम दासवाणी नाम्या काश्यपगोत्रोद्भवस्य संजय कुशीराम दासवाणी नाम्या काश्यपगोत्रोद्भवस्य कार्तिक संजय दासवाणी नाम्या काश्यपगोत्रोद्भवस्य कुशीराम बनासिंग दासवाणी नाम्या जिंदालगोत्रोद्भवस्य अनुराधा पिटले नाम्या काश्यपगोत्रोद्भवस्य मनीष भंडी नाम्या काश्यपगोत्रोद्भवस्य अमृता शाह नाम्या काश्यपगोत्रोद्भवस्य दीपक कुमार शाह नाम्या अलम्ब्यानगोत्रोद्भवस्य अमार्त्यराय नाम्या अलम्ब्यानगोत्रोद्भवस्य अपालमित्रा नाम्या अलम्ब्यानगोत्रोद्भवस्य अनहिता राय नाम्या कड्मिनालगोत्रोद्भवस्य महेन्द्र नाम्या कड्मिनालगोत्रोद्भवस्य श्रीशा नाम्या कड्मिनालगोत्रोद्भवस्य अभिराम नाम्या कड्मिनालगोत्रोद्भवस्य केली नाम्या श्रीवत्सगोत्रोद्भवस्य रघुनाथ नाम्या श्रीवत्सगोत्रोद्भवस्य रंगनायकी नाम्या श्रीवत्सगोत्रोद्भवस्य विजय राघवन नाम्या श्रीवत्सगोत्रोद्भवस्य श्रीवीणा नाम्या श्रीवत्सगोत्रोद्भवस्य विनीत श्रीरंगराजन नाम्या श्रीवत्सगोत्रोद्भवस्य अनंतरंगन नाम्या वडूलं गोत्रोद्भवस्य ऋतिका रामप्रसाद नाम्याः नित्राय गोत्रोद्भवस्य प्रभाकर नाम्याः नित्रिया प्रकाशप गोत्रोद्भवस्य रेवती प्रभाकर नाम्या नित्राय प्रकाशप गोत्रोद्भवस्य मनोज प्रभाकर नाम्याः नित्यार प्रकाशप गोत्रोद्भवस्य प्रवीण प्रभाकर नाम्याः पैडपल्ल गोत्रोद्भवस्य भानुमती नायडू नाम्याः पैडिपल्ल गोत्रोद्भवस्य श्रीनिवास नायडू नाम्याः पैडिपल्ल गोत्रोद्भवस्य श्रीलक्ष्मी नायडू नाम्याः पैडपल्ल गोत्रोद्भवस्य राजेश नायडू नाम्याः कौशल गोत्रोद्भवस्य राकेश कुमार नागेना नाम्याः श्रीवत्स गोत्रोद्भवस्य बंपीदपति भैरव कृष्णा नाम्याः कृष्णत्रेय गोत्रोद्भवस्य विष्णुपत्री नाम्याः कृष्णत्रेय गोत्रोद्भवस्य प्रवासी पत्री नाम्याः कृष्णात्रेय गोत्रोद्भवस्य रोहन पत्री नाम्याः कृष्णात्रेय गोत्रोद्भवस्य रोनव पत्री नाम्याः पूतमानस गोत्रोद्भवस्य चिन्मयी नाम्याः काश्यप गोत्रोद्भवस्य कुमारी निशा नंदेश्वर भगालकर नाम्याः ओस्वाल गोत्रोद्भवस्य देवांश जैन नाम्याः गौतम गोत्रोद्भवस्य अपर्णवल्ली व्यामजाला कृष्णयोगी कुल्लूर नाम्याः गौतम भारद्वाज गोत्रोद्भवस्य गोपाल कृष्णमूर्ति व्यामजाला नाम्याः गौतम भारद्वाज गोत्रोद्भव कृष्णकुमारी व्यामजाला नाम्याः गौतम भारद्वाज गोत्रोद्भवस्य अजय शंकर व्यामजाल नाम्याः गौतम भारद्वाज गोत्रोद्भवस्य अनुषा पूर्वी नाम्याः आशीष बनिक नाम्याः रूपा बनिक नाम्याः अभिषेक बनिक नाम्याः सिद्धि बनिक नाम्याः सुमित सहा नाम्याः अर्पिता सहा नाम्याः पमिडिपाल गोत्रोद्भवस्य सत्यनारायण नाम्याः पामडिपल्ल गोत्रोद्भवस्य अनुराधा नाम्याः पामडिपल्ल गोत्रोद्भवस्य ललिता चंद्र नाम्याः पामडिपल्ल गोत्रोद्भवस्य भरत चंद्रा नाम्याः काश्यप गोत्रोद्भवस्य कृतिका नक्षत्रे शास्त्री लक्ष्मीनारायण वेंकटेश्वर प्रसाद नाम्याः काश्यप गोत्रोद्भवस्य उत्तराबाधा नक्षत्रे शास्त्री चैतन्य नाम्याः काश्यप गोत्रोद्भवस्य रेवती नक्षत्रे शास्त्री दिव्या धीमंत नाम्याः काश्यप गोत्रोद्भवस्य भरणी नक्षत्रे शास्त्री लेखा रम्या नाम्याः काश्यप गोत्रोद्भवस्य संदीप पांडे नाम्याः काश्यप गोत्रोद्भवस्य गौरव पांडे नाम्याः काश्यप गोत्रोद्भवस्य भावेश पांडे नाम्याः काश्यप गोत्रोद्भवस्य पंकज पांडे नाम्याः काश्यप गोत्रोद्भवस्य अथर्व पांडे नाम्याः काश्यप गोत्रोद्भवस्य पूनम पांडे नाम्याः अंगिरस गोत्रोद्भवस्य अनंत सिंगा नाम्याः भारद्वाज गोत्रोद्भवस्य सिंगड प्रियदर्शिनी नाम्याः भारद्वाज गोत्रोद्भवस्य अर्क सत्पति नाम्याः भारद्वाज गोत्रोद्भवस्य देवी प्रसाद सत्पति नाम्याः भारद्वाज गोत्रोद्भवस्य इप्सिता सत्पति मुद्गल गोत्रम भारद्वाज गोत्रोद्भवस्य सौम्या प्रियदर्शिनी मुद्गल गोत्रोद्भवस्य अत्रि गोत्रोद्भवस्य सुनीता राजेश यादव नाम्या अत्रि गोत्रोद्भवस्य राजेश जंगी यादव नाम्या अत्रि गोत्रोद्भवस्य स्नेहा राजेश यादव नाम्या अत्रि गोत्रोद्भवस्य भानुप्रताप राजेश यादव नाम्या नागेश्वर गोत्रोद्भवस्य रामुडु रेड्डी नाम्या नागेश्वर गोत्रोद्भवस्य आर्णव रेड्डी नाम्या नागेश्वर गोत्रोद्भवस्य हेमंत रेड्डी नाम्या नागेश्वर गोत्रोद्भवस्य केटम रेड्डी नाम्या नागेश्वर गोत्रोद्भवस्य जयंती रेड्डी नाम्या नागेश्वर गोत्रोद्भवस्य युधिष्ठिर रेड्डी नाम्या अयोध्यवासी सुनर काश्यप गोत्रोद्भवस्य निशांत रंजन वर्मा नाम्या काश्यप गोत्रोद्भवस्य केशवराव नाम्या काश्यप गोत्रोद्भवस्य अरुणा नाम्या काश्यप गोत्रोद्भवस्य जयप्रसाद नाम्या काश्यप गोत्रोद्भवस्य कल्पना नाम्या काश्यप गोत्रोद्भवस्य तेजेश्वर नाम्या काश्यप गोत्रोद्भवस्य शैलजा नाम्या शिवगोत्रोद्भवस्य गणेश कुमार नाम्या शिवगोत्रोद्भवस्य नीमा नाम्या भारद्वाज गोत्रोद्भवस्य कृष्णन नाम्या भारद्वाज गोत्रोद्भवस्य आरुष नाम्या भारद्वाज गोत्रोद्भवस्य राजश्री नाम्याः कौशल गोत्रोद्भवस्य अनीश कपूर नाम्या कौशल गोत्रोद्भवस्य अंजू कपूर नाम्या काश्यप गोत्रोद्भवस्य कल्पना वेलुकुट्टी नाम्या काश्यप गोत्रोद्भवस्य उत्तराभादा नक्षत्रे संजीव कटेरमाल नाम्याः काश्यप गोत्रोद्भवस्य उत्तराषाढा नक्षत्रे ज्योति साहनी नाम्याः वीरवंश गोत्रोद्भवस्य मीना साहनी नाम्याः काश्यप गोत्रोद्भवस्य दीपक गुप्ता नाम्याः काश्यप गोत्रोद्भवस्य भास्कर सुब्रमण्यन नाम्याः कौशिक गोत्रोद्भवस्य रुक्मिणी कल्पना कंदराज नाम्याः कौशिक गोत्रोद्भवस्य आरुष नाम्याः मुद्गल गोत्रोद्भवस्य अमित दत्ता नाम्याः मुद्गल गोत्रोद्भवस्य इकट्टा दत्ता नाम्याः शांडिल्य गोत्रोद्भवस्य इंद्रजीत सिंह नाम्याः शांडिल्य गोत्रोद्भवस्य गोपाल सिंह नाम्याः भारद्वाज गोत्रोद्भवस्य नीतीश सिंह नाम्याः शंकायन गोत्रोद्भवस्य सपना देवी नाम्याः भारद्वाज गोत्रोद्भवस्य ज्ञान सिंह नाम्याः भारद्वाज गोत्रोद्भवस्य मिथिलेश देवी नाम्याः भारद्वाज गोत्रोद्भवस्य नीलेश सिंह नाम्याः भारद्वाज गोत्रोद्भवस्य जनकी देवी नाम्याः शिवगोत्रोद्भवस्य गोविंद जगदीश नाम्याः काश्यप गोत्रोद्भवस्य ज्योति मेहता नाम्याः काश्यप गोत्रोद्भवस्य अनिल मेहता नाम्याः नागस्य गोत्रोद्भवस्य मोनिका साहू नाम्याः नागस्य गोत्रोद्भवस्य ज्ञानेन्द्र साहू नाम्याः भारद्वाज गोत्रोद्भवस्य सभ्यसाची महोपात्रा नाम्याः नंदीगोत्रोद्भवस्य सूर्यकांत देहाले नाम्याः नंदीगोत्रोद्भवस्य गुंजन देहाले नाम्याः नंदीगोत्रोद्भवस्य वैष्णवी देहाले नाम्याः नंदीगोत्रोद्भवस्य उन्नति देहाले नाम्याः अविनाश बेहेरा नाम्याः अक्षय कुमार बेहेरा नागस्य गोत्रोद्भवस्य अविनाश बेहरा अक्षय कुमार बेहरा दली बेहरा नरेंद्र कुमार सवानी स्वयं नाम देस्य पोगुनुरी गोत्रोद्भवस्य प्रवलिका अवउल्ला नाम्याः काश्यप गोत्रोद्भवस्य गोपालकृष्णा नाम्याः काश्यप गोत्रोद्भवस्य कोटेश्वरम्मा नाम्याः काश्यप गोत्रोद्भवस्य रमा नाम्याः काश्यप गोत्रोद्भवस्य जयवंत नाम्याः काश्यप गोत्रोद्भवस्य निरुद्ध नाम्याः काश्यप गोत्रोद्भवस्य मल्लिका नाम्याः काश्यप गोत्रोद्भवस्य हरप्रीत सिंह कोहली नाम्याः काश्यप गोत्रोद्भवस्य हरविंदर कौर नाम्याः काश्यप गोत्रोद्भवस्य तनप्रीत कौर नाम्याः काश्यप गोत्रोद्भवस्य जसकिरत कौर नाम्याः काश्यप गोत्रोद्भवस्य बलदीप सिंह नाम्याः स्वामी गौतम गोत्रोद्भवस्य शालिनी नाम्याः काश्यप गोत्रोद्भवस्य धर्मेश दालवाड़ी नाम्याः काश्यप गोत्रोद्भवस्य मिहिर राजेश कुमार सोनी नाम्याः शिवगोत्रोद्भवस्य शिवकुमार नाम्याः स्वगोटदास नाम्याः पराशर गोत्रोद्भवस्य प्राणाया पंडा गोत्रोद्भवस्य पराशर गोत्रोद्भवस्य ममता कुमारी साहू पराशर गोत्रोद्भवस्य वृंदावन पंडा नाम्याः पराशर गोत्रोद्भवस्य रहस बिहारी पनिग्राही नाम्याः कोनोश्य गोत्रोद्भवस्य प्रियांका पांडा नाम्याः पराशर गोत्रोद्भवस्य प्रियांका पांडा कोनोश्य गोत्रायाः पराशर गोत्रोद्भवस्य अक्षता पनिग्राही कोनाश्य गोत्रभ्यः मांजोर पावर गोत्रोद्भवस्य प्रकाश देवी नाम्याः मांजू और पवार गोत्रोद्भवस्य बेटा पुष्पेंद्र मंजू नाम्याः मांजू और पवार गोत्रोद्भवस्य दामाद अनीप पवार नाम्याः मांजू और पवार गोत्रोद्भवस्य बेटी हर्षिता पवार नाम्याः वत्स गोत्रोद्भवस्य मनोज कुमार झा नाम्याः वत्स गोत्रोद्भवस्य प्रियंका झा नाम्याः वत्स गोत्रोद्भवस्य सत्यभामा झा नाम्याः वत्स गोत्रोद्भवस्य डॉक्टर प्रभात मालविया नाम्याः वत्स गोत्रोद्भवस्य संगीता मालविया नाम्याः वत्स गोत्रोद्भवस्य गौरांगी मालविया नाम्याः पौचा कुलगोत्रोद्भवस्य संतोष नाम्याः त्रिगोत्रोद्भवस्य गीत विजय हुक्केरीकर नाम्याः त्रिगोत्रोद्भवस्य मेघा विजय हुक्केरीकर नाम्याः त्रिगोत्रोद्भवस्य गौरी गीत हुक्केरी नाम्याः अत्रिगोत्रोद्भवस्य श्रीनिका गीत हुक्केरी नाम्याः अत्रेय गोत्रोद्भवस्य कडाम्बी शेषसाई नाम्याः अत्रेय गोत्रोद्भवस्य लक्ष्मी शेषसाई नाम्याः भारद्वाज गोत्रोद्भवस्य अभय अशोकराव नाम्याः अभय अशोकराव दुग्गांकर नाम्याः भारद्वाज गोत्रोद्भवस्य धनश्री अभय दुग्धांकर नाम्याः शांडिल्य गोत्रोद्भवस्य सुसवन मैती नाम्याः शांडिल्य गोत्रोद्भवस्य सुरेश नाम्याः काश्यप गोत्रोद्भवस्य लीना मानकर नाम्याः। सर्वेषां सकुटुम्बानां क्षेमस्थैर्य विजयवीर्याभयारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं अहोबलक्षेत्रे श्री लक्ष्मी नरसिंह जपयज्ञाकं कर्म करिष्ये। यजमानस्य गर्गगोत्रोद्भवस्य शिवी सुहाने नाम्याः काश्यपगोत्रोद्भवस्य अमीर अबुल नाम्याः भास्कर महर्षि गोत्रोद्भवस्य विनय नाम्याः कौंडिन्य गोत्रोद्भवस्य भवानी प्रसाद नाम्याः कौंडिन्य गोत्रोद्भवस्य उमा नाम्याः कौंडिन्यस गोत्रोद्भवस्य जयंती आदित्या नाम्याः कौंडिन्यस गोत्रोद्भवस्य तेजश्री नाम्याः अंधऋषि गोत्रोद्भवस्य जडुनाथ मंडल नाम्याः त्रिगोत्रोद्भवस्य तमाल अच्युतदास नाम्याः काश्यप गोत्रोद्भवस्य साई सौम्या पार्थ अधिर्वर्मा हरिवर्मा नाम्याः कविता नाम्याः गौतम वर्मा नाम्याः कृष्णम राजू नाम्याः कौर गोत्रोद्भवस्य परम ज्योत नाम्याः अमित नाम्याः काश्यप गोत्रोद्भवस्य गुप्तार्या नाम्याः काश्यप गोत्रोद्भवस्य कैलाशनाथ शर्मा नाम्याः काश्यप गोत्रोद्भवस्य ऐशानी शर्मा नाम्याः काश्यप गोत्रोद्भवस्य राजेश कुमार शर्मा नाम्याः काश्यप गोत्रोद्भवस्य अत्रि शर्मा नाम्याः नंदर्षि गोत्रोद्भवस्य अनुपा पौल नाम्याः काश्यप गोत्रोद्भवस्य अरुल मोजी चेल्वन नाम्याः विपल पिंबाल गोत्रोद्भवस्य MVRK Apparao नाम्याः विपाल बाल पिंबाल गोत्रोद्भवस्य MV Padmashri नाम्याः विपाल बाल पिंबाल गोत्रोद्भवस्य लक्ष्मी रितिका नाम्याः विपाल बाल पिंबाल गोत्रोद्भवस्य प्रवलिका नाम्याः विपाल बाल पिंबाल गोत्रोद्भवस्य दीपक नाम्याः विपाल बाल पिंबाल गोत्रोद्भवस्य कोनार्क नाम्याः काश्यप गोत्रोद्भवस्य ऋषभ तेजुजा नाम्याः मरीचि गोत्रोद्भवस्य धनी नाम्याः मरीचि गोत्रोद्भवस्य मडेलियान्ने नाम्याः क्रतुगोत्रोद्भवस्य प्रसाद नाम्याः वसिष्ठ गोत्रोद्भवस्य माताजी नाम्याः त्रिगोत्रोद्भवस्य दक्षिणा नाम्याः क्रतुगोत्रोद्भवस्य मैग्जिम नाम्याः उपमन्य गोत्रोद्भवस्य गोपीनाथ जानी नाम्याः उपमन्य गोत्रोद्भवस्य सुचाक जानी नाम्याः करिमेल्ल गोत्रोद्भवस्य पोट्लूरी रवि नाम्याः करिमेल्ल गोत्रोद्भवस्य पोट्लूरी श्यामला नाम्याः करिमेल्ल गोत्रोद्भवस्य पोट्लूरी जयदीप कुमार नाम्याः करिमेल्ल गोत्रोद्भवस्य पोट्लूरी अक्षय नाम्याः करिमेल्ल गोत्रोद्भवस्य दुर्गा प्रसाद नाम्याः करिमेल्ल गोत्रोद्भवस्य ललिता नाम्याः शिवगोत्रोद्भवस्य पुनर्पोषनक्षत्रं पुष्पवल्ली नाम्याः काश्यप गोत्रोद्भवस्य अजित कुमार नाम्याः काश्यप गोत्रोद्भवस्य अरुणाजित कुमार नाम्याः वीरगोत्रोद्भवस्य वीरेश कोट्नूर नाम्याः वीरगोत्रोद्भवस्य कल्याणी कोट्नूर नाम्याः वीरगोत्रोद्भवस्य सीमा कोट्नूर नाम्याः वीरगोत्रोद्भवस्य राजेंद्र कोट्नूर नाम्याः शाण्डिल्य गोत्रोद्भवस्य अर्नबी भेज नाम्याः शिलकोटि गोत्रोद्भवस्य मल्लाडी ऐश्वर्या अमरनाथ नाम्याः शिलकोटि गोत्रोद्भवस्य मल्लाडी अमरनाथ नाम्याः रामराज नायडू नाम्याः शिलकोटि गोत्रोद्भवस्य मल्लाडी अधीरा अमरनाथ नाम्याः कम्मावारी गोत्रोद्भवस्य अनुषा नाम्याः कुत्सस गोत्रोद्भवस्य प्रणव कुमार सुबोध शुक्ला नाम्याः कौशल गोत्रोद्भवस्य निखिल वर्मा नाम्याः कौशल गोत्रोद्भवस्य प्रकृति वर्मा नाम्याः कौशल गोत्रोद्भवस्य सियोना वर्मा नाम्याः कौशल गोत्रोद्भवस्य निर्विवेक वर्मा नाम्याः श्रीवत्स गोत्रोद्भवस्य श्रीकांत चन्नकेशवलु नाम्याः श्रीवत्स गोत्रोद्भवस्य हविषा चन्नकेशवलु नाम्याः श्रीवत्स गोत्रोद्भवस्य वेंकटेश्वर राव चन्नकेशवलु नाम्याः श्रीवत्स गोत्रोद्भवस्य रामालक्ष्मा चन्नकेशवलु नाम्याः नरुत्लगोत्रोद्भवस्य अलेख्यरेड्डी नाम्याः रेचार्लगोत्रोद्भवस्य सर्वन्तीदाश्री मकर राशि उत्तराषाढ़ नक्षत्रे सर्वंत्री दासरी नाम्याः रेचर्ल गोत्रोद्भवस्य दासरी प्रकाश नाम्याः रेचर्ल गोत्रोद्भवस्य दासरी रुचिला नाम्याः पैडिपल्ल गोत्रोद्भवस्य तोलेटी महेश बाबू नाम्याः पैडिपल्ल गोत्रोद्भवस्य तोलेटी झांसी राणी नाम्याः भारद्वाज गोत्रोद्भवस्य विनय राजू नाम्याः पैडिपल्ल गोत्रोद्भवस्य संध्यावाणी नाम्याः समर्पयामि। आवाहयामि। आसनं समर्पयामि। पादारविन्दयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे आचमनीयं समर्पयामि। ओम स्नानं समर्पयामि। स्नानानंतर पुनराचमनं समर्पयामि। ॐ वस्त्रं समर्पयामि, आभरणं समर्पयामि। गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियं। गन्धं समर्पयामि, अक्षतान् समर्पयामि, सुगन्धीनि सुपुष्पाणि माल्यानि विविधानि च सम्पादितानि रम्याणि पुष्पाणि प्रतिगृह्यताम्। पुष्पाणि समर्पयामि। श्रीलक्ष्मीनरसिंहाय नमः। नामपूजाराधनं करिष्ये। केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, श्रीमहालक्ष्मीदेव्यै नमः। ॐ श्रीलक्ष्मीनरसिंहाय नमः। नामपूजां समर्पयामि। अथ मङ्गलनीराजनं करिष्ये। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् सम्बाहुभ्यां नमति सम्पतत्रैर्द्यावा पृथिवी जनयन् देव एकः। ॐ ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त लक्ष्मीनरसिंहाय नमः। महामङ्गलनीराजनं समर्पयामि। देवतारक्षां शिरसा गृह्णामि। ॐ लक्ष्मीनरसिंह। ॐ श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। ॐ दीपमूले स्थितो ब्रह्मा दीपमध्ये जनार्दन दीपाग्रे शंकर प्रोक्तो दीपज्योति नमोस्तुते। दीपदेव्यै नमः। जलगन्धाद्युपचार पूजां समर्पयामि। ॐ नादशब्दमयीं घण्टां सर्वविघ्नापहारिणीं पूजयेदस्त्रमन्त्रेण देवस्य प्रीतिकारणात् आगमार्थं तु देवानां गमनार्थं तु रक्षसाम् आदौ घण्टारवं नित्यं देवताह्वानलक्षणम् एष रक्षो हर श्रीमान् सर्वासुरविनाशनः अनेन घण्टामभ्यर्चा वादयेत्ता मनोहराम् भूशुद्ध्यर्थं यागभूमिं गन्धाद्यैरर्चयेत् जपेत्। ॐ आसनदेवताभ्यो नमः। जलगन्धाद्युपचारपूजां समर्पयामि। ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपे विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नच्छिदे तस्मै श्रीगणाधिपतये नमः। ॐ श्री लक्ष्मीनारायणाभ्यां नमः। श्री उमामहेश्वराभ्यां नमः। श्री वाणीहिरण्यगर्भाभ्यां नमः। श्री सीतारामाभ्यां नमः। श्री शचिपुरंदराभ्यां नमः। श्री अरुंधति वसिष्ठाभ्यां नमः। ॐ दुर्गायै नमः। ॐ गणपतये नमः। ॐ क्षेत्रपालाय नमः। ॐ वास्तुपुरुषाय नमः। ॐ मातृभ्यो नमः। ॐ पितृभ्यो नमः। ॐ गुरुभ्यो नमः। ॐ आचार्येभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामाधिदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सर्वाभ्यो देवताभ्यो नमः। ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः। श्रीमद्भगवद्बोधायन आचार्येभ्यो नमः। पूजा प्रारंभकालः सुमुहूर्तमस्तु देववन्तो ओब्रुवन्तो। पूजा प्रारंभकालः सुमुहूर्तो अस्तु। ॐ भगवतो महापुरुषस्य विष्णोः विष्णोः विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीहरेः श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतखण्डे भारतवर्षे महामेरोः दक्षिणे पार्श्वे श्रीमद्गोदावर्याः दक्षिणे तीरे श्रीरामक्षेत्रे दण्डकारण्ये सह्यपर्वते शालिवाहन शकाब्दे अस्मिन् वर्तमानकाल व्यवहारिके विश्वावसुनाम संवत्सरस्य ॐ उत्तरायणे ग्रीष्म ऋतौ ज्येष्ठमासे ओम शुक्ले पक्षे अद्य एकादश्यां तिथौ अद्य वासरः भार्गववासरे युक्तायां शुभवारतिथि नक्षत्र योगकर्ण एवं गुणविशेषण विशिष्टायां पुण्यायां पुण्यकाले महापुण्य शुभतिथौ ओम विशेषतः श्री लक्ष्मी नरसिंहस्वामी संपूर्ण अनुग्रह कृपा कटाक्ष सिद्ध्यर्थं यजमानस्य उद्योग क्षेत्रे व्यवहार क्षेत्रे उद्यम क्षेत्रे व्यापार क्षेत्रे कृषि क्षेत्रे दिने दिने अभिवृद्धि प्राप्त्यर्थं स्थिर आरोग्य भाग्य सौभाग्यप्राप्त्यर्थं गृहे अलक्ष्मी निवारणद्वारा महालक्ष्म्याः स्थैर्यता शुभता सिद्ध्यर्थं दिने दिने धन कनक वस्तु वाहन पुत्र पौत्रादि अष्ट ऐश्वर्याणाम् अभिवृद्धि प्राप्त्यर्थं समस्त दुष्ट ग्रहचार दोष निःशेष परिहारार्थं विशेषतः समस्त ऋणमुक्ति प्राप्त्यर्थं लक्ष्मी नरसिंहस्वामी संपूर्ण अनुग्रह कृपा कटाक्ष सिद्ध्यर्थम अहोबल लक्ष्मी नरसिंहस्वामी अनुग्रह प्राप्त्यर्थम नवनरसिंहस्वामी संपूर्ण अनुग्रह कृपा कटाक्ष रक्षा प्राप्त्यर्थम स्थिर आरोग्य प्राप्त्यर्थम उद्योग क्षेत्रे दिने दिने अभिवृद्धि प्राप्त्यर्थम ओम श्री लक्ष्मी नरसिंहस्वामी श्री नवनरसिंहस्वामी हवनांगतया विहितम अहोबल क्षेत्र श्री महाबल नरसिंहस्वामी संपूर्ण अनुग्रह कृपा कटाक्ष सिद्ध्यर्थम ओम हवनांगतया विहितम ओम निर्विघ्नता सिद्ध्यर्थम महागणपति पूजाराधनम तथा च ओम शुद्ध्यर्थम शांत्यर्थम पुष्ट्यर्थम तुष्ट्यर्थम वृद्ध्यर्थम अभ्युदयार्थं च स्वस्ति पुण्याह वाचनम देवता सानिध्य प्राप्त्यर्थम ओम कलशस्थापन पूजाराधनं करिष्ये। ओम निर्विघ्नता सिद्ध्यर्थम महागणपति पूजाराधनं करिष्ये। हस्ते पुष्पाक्षतान् गृहीत्वा महागणपतिं ध्यायेत्। ओम गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सेदसादनं श्रीविघ्नेश्वराय नमः। भूर्भुवस्सुवरोम महागणपतिम् आवाहयामि स्थापयामि पूजयामि। महागणपतये नमः। ओम षोडशोपचार पूजां करिष्ये। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादारविन्दयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्नानं समर्पयामि स्नानानन्तर पुनराचमनं समर्पयामि वस्त्रं समर्पयामि आभरणं समर्पयामि गन्धं समर्पयामि अक्षतान् समर्पयामि पुष्पाणि समर्पयामि। अथ नाम पूजाराधनं करिष्ये। सुमुखाय नमः, एकदन्ताय नमः, कपिलाय नमः, गजकर्णकाय नमः, लंबोदराय नमः, विकटाय नमः, विघ्नराजाय नमः, गणाधिपाय नमः, धूम्रकेतवे नमः, गणाध्यक्षाय नमः, बालचंद्राय नमः, गजाननाय नमः। नाम पूजां समर्पयामि। महागणपतये नमः। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपं समर्पयामि, दीपं समर्पयामि, नैवेद्यार्थे पुरतः कदलीफलनैवेद्यं निवेदयामि स्वाहा। ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। कृपया प्रतिगृह्यताम्। समर्पितनैवेद्यं विसर्जयामि। मुखवासनार्थे तांबूलं निवेदयामि। पूजा संपूर्णार्थे सुवर्णपुष्पदक्षिणां समर्पयामि। अथ मंगलनीराजनं करिष्ये। विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् संबाहुभ्या नमति संपतत्रैर्द्या वा पृथिवे जनयन् देव एकः। कर्पूरमंगलनीराजनं समर्पयामि। देवता रक्षां शिरसा गृह्णामि। गणेश महाराज के जय। महागणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। प्रार्थनं करिष्ये। ओम नमो नमो गणेशाय विघ्नेशाय नमो नमः। विनायकाय वैतुभ्यं विकृताय नमो नमः। महागणपतये नमः। प्रार्थनां समर्पयामि। ओम मया कृतयावच्छक्ति पूजा आराधनेन ओम श्री महागणपतिः प्रीयताम्। अथ क्षेत्रस्याधिपतिं प्रार्थयेत्। क्षेत्रपालाय नमः। वास्तुपुरुषाय नमः। प्रार्थनां समर्पयामि। गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरवे नमः। गणपतये नमः। क्षेत्रपालाय नमः। वास्तुपुरुषाय नमः। प्रार्थनां समर्पयामि। इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सफलावाप्तिर्भवेज्जन्मनि जन्मनि। फलं समर्पयामि। शान्त्यर्थं पुष्ट्यर्थं तुष्ट्यर्थं वृद्ध्यर्थं अभ्युदयार्थं च स्वस्ति पुण्याहवाचनाख्यं कर्म करिष्ये। ओम कलशस्य मुखे विष्णोः कण्ठे रुद्रसमाश्रितः मूले तत्र स्वो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणः अङ्गैः सर्वे कलशन्तु समाश्रिताः। तत्र गायत्री सावित्री शान्तिः पुष्टिकरी तथा आयान्तु करिष्यमाण कार्यार्थं दुरितक्षयकारकाः सर्वे समुद्राः सरितस्तीर्थानि जलदानदाः गंगे च यमुने चैव गोदावरी सरस्वते नर्मदा सिन्धु कावेरे कलशेऽस्मिन् सन्निधिं कुरु। मातृदेवो भव पितृदेवो भव। आचार्य देवो भव अतिथि देवो भव इत्याशिषः प्रार्थयित्वा ब्राह्मणहस्ते जलं ददाते। ॐ आपः शिवा आपसन्तो ॐ गन्धाः सुगन्धाः पान्तो ॐ अक्षताः अस्तु अक्षतमरिष्टं च पुष्पाणि पान्तो संश्रेयमस्तु स्वस्ति दक्षिणाः पान्तो बौधेयञ्चास्तु पुण्यं वर्धताम्। ॐ यं कृत्वा सर्ववेदयज्ञक्रियाकरणकर्मारम्भा शुभा शोभनाश्च प्रवर्तन्ते तमः ओंकारमादिं कृत्वा भवद्भिरनुज्ञातः पुण्याहं वाचयिष्ये। ॐ वाच्यताम्। पुण्यं वर्धताम यं कृत्वा सर्ववेदयज्ञक्रियाकरणकर्मारम्भा शुभा शोभनाश्च प्रवर्तन्ते तमः ओंकारमादिं कृत्वा भवद्भिरनुज्ञातः पुण्याहं वाचयिष्ये। ॐ वाच्यताम्। ॐ इडादेवहोर्मनुर्यज्ञनिर्बृहस्पतिरुक्थामदानि शगुंसि षद्विश्वे देवासु उक्तवाच पृथिवीमातर्मामाहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्य देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्या मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरोनुमदन्तो। ॐ मनः समाधीयताम समाहितमनसस्मः प्रसीदन्तु भवन्तः प्रसन्ना स्मः। ॐ शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु शिवं कर्मास्तु कर्मसिद्धिरस्तु इष्टसंपदस्तु पुत्रसंपदस्तु सरस्वती संपदस्तु आहाराहाराभिवृद्धिरस्तु। ॐ यत्पुण्यं नक्षत्रं तद्वत्कुर्वेतो विषम यदा वै सूर्य उदयते अथ नक्षत्रं नेते यावति तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावति कुर्वेत यत्कार्ये स्यात् पुण्याः एव कुरुते तानि वा एतानि नक्षत्राणि यान्येव देव नक्षत्राणि तेषु कुर्वेते कार्ये स्यात् पुण्याः एव कुरुते। मह्यं सह कुटुम्बने महानमस्कुर्वाणाय आशीर्वचनवेक्षमाणाय अद्य करिष्यमाण संकल्पित ॐ श्री नरसिंहस्वामी नवनरसिंहस्वामी हवनकर्मणः पुण्याहं भवन्तो ओब्रुवन्तो। ॐ पुण्याहं पुण्याहं भवन्तो ओब्रुवन्तो। ॐ पुण्याहं पुण्याहं भवन्तो ओब्रुवन्तो। ॐ पुण्याहं। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ मह्यं सह कुटुम्बिने महाजनान्वस्कुर्वाणाय आशीर्वचनवेक्षमाणाय अद्य करिष्यमाण संकल्पित समस्त देवताराधन कर्मणे ॐ स्वस्ति भवन्तो अब्रुवन्तो आयुष्मते स्वस्ति स्वस्ति भवन्तो अब्रुवन्तो आयुष्मते स्वस्ति स्वस्ति भवन्तो अब्रुवन्तो आयुष्मते स्वस्ति। ॐ मह्यं सह कुटुम्बिने महाजनान्वस्कुर्वाणाय आशीर्वचनवेक्षमाणाय अद्य करिष्यमाण संकल्पित समस्त देवताराधन कर्मणः वृद्धिं भवन्तो ओब्रुवन्तो। ॐ वृद्ध्यतां वृद्धिं भवन्तो ओब्रुवन्तो। ॐ वृद्ध्यतां वृद्धिं भवन्तो ओब्रुवन्तो। ॐ वृद्ध्यतां। शुक्र अंगारक बुध बृहस्पति शनैश्चर राहु केतु सोम सहिता सर्वे ग्रहाः प्रियन्तां सपरिवार श्री कुलदेवता अप्रियन्तां ग्रामाधिदेवता अप्रियन्तां। ॐ सपरिवार श्री अहोबल लक्ष्मी नरसिंहस्वामी प्रियतां नवनरसिंहस्वामी प्रियतां अनाम्नादिषु प्रजापति प्रियतां शकुन निवृत्ता शुभन्त्वा शूद्रस्वा शूद्रसु सर्वग्रासकसितमस्तु ईशान्यां बहिर्देशे अरिष्ट निरसनमस्तु यत् पापं तत्प्रत्ययतमस्तु यच्छ्रेयसस्तु उत्तरे कर्मण्य विघ्नमस्तु उत्तरोत्तराः क्रियाः शुभाः समद्यन्तां तिथिकरण मुहूर्त नक्षत्र दिग्देवता प्रियन्ताम्। कलश जलम अन्योन्यं सग्स्राव्य तज्जलं पात्रान्तरे निनीय तत्र हिरण्यं निधाय दर्भैः प्रोक्षेयुः। ॐ येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगुं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे। इन्द्रः सुनीते सह मा पुनातु सोमस्वस्त्यावरुणः समीक्षा यमो राजा प्रवणाभिः पुनातु मा जातवेदा मूर्जयन्त्या पुनातु। ॐ अनेन पुण्याह वाचन कर्मणा श्री परमेश्वरः प्रियताम वरुण प्रसीद महागणपति प्रसीद प्रसीद प्रसादान् देहि सुप्रसादः अस्तु। वरुणाय नमः यथास्थानमुद्वासयामि। निर्विघ्नमहागणपतये नमः यथास्थानमुद्वासयामि। कुत आजात कुत इयं वृष्टिर्वाग्देव अस्य विसर्जनाय। ॐ श्री गणेशाय नमः। श्री गुरुभ्यो नमः। पूर्वोच्चरित संकल्पोक्त संपूर्ण शुभ फल प्राप्त्यर्थम विशेषतः श्री लक्ष्मी नरसिंह स्वामी संपूर्ण अनुग्रह कृपा कटाक्ष सिद्ध्यर्थम ओम अहोबल क्षेत्र श्री नरसिंह स्वामी अनुग्रह प्राप्त्यर्थम श्री नरसिंह स्वामी अनुग्रह कृपा कटाक्ष सिद्ध्यर्थम देवता सानिध्य प्राप्त्यर्थम कलश स्थापन पूजाराधनं करिष्ये। ओम। अथ कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्र सुब्रह्मः मध्ये मातृगणा स्मृताः कुक्षौ तु सागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणः अङ्गैष सहिता सर्वे कलशन्तु समाश्रिताः। अत्र गायत्रे सावित्रे शान्तिः पुष्टिकरे तथा आयान्तु करिष्यमाणकार्यार्थं दुरितक्षयकारकाः सर्वे समुद्राश्रितस्तीर्थानि जलदा नदाः गङ्गे च यमुने चैव गोदावरी सरस्वते नर्मदा सिन्धु कावेरी कलशेऽस्मिन् सन्निधिं कुरु। ओम हस्ते पुष्पाक्षतान् गृहीत्वा ओम वरुणाय नमः भूर्भुवस्वरोम एषु कलशेषु वरुणाय नमः वरुणम् आवाहयामि स्थापयामि पूजयामि वरुणाय नमः। लं पृथिव्यात्मने नमः गन्धं कल्पयामि। हम आकाशात्मने नमः पुष्पं कल्पयामि। यं वायुवात्मने नमः धूपं कल्पयामि। रं तेजोमयात्मने नमः दीपं कल्पयामि। अम अमृतात्मने नमः नैवेद्यं कल्पयामि। पंचोपचार पूजां समर्पयामि। मया कृत यावच्छक्ति पूजा आराधनेन ओम भगवान वरुणः प्रीयताम्। ओम पुनः कलशं सृष्ट्वा देवता भावयेत्। ओम गंगे च यमुने चैव गोदावरी सरस्वते नर्मदा सिंधु कावेरी कलशेऽस्मिन् सन्निधिं कुरु। ओम भूर्भुवस्सुवरोम। अथ श्री लक्ष्मी नरसिंहस्वामिने नमः। अत्रागच्छागच्छ आवाहयिष्ये। ओम वज्रनखाय विद्महे तीक्ष्णदग्ष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात्। भूर्भुवस्सुवरोम सशक्ते सांग सायुध सवाहन सपरिवार सर्वालंकार भूषिता श्री लक्ष्मी नरसिंहाय नमः। अत्रागच्छागच्छ आवाहयिष्ये। ओम भूः लक्ष्मी नरसिंहस्वामिम् आवाहयामि। ओम भुवः लक्ष्मी नरसिंहस्वामिम् आवाहयामि। ओम स्वः लक्ष्मी नरसिंहस्वामिम् आवाहयामि। भूर्भुवस्सुवः लक्ष्मी नरसिंहस्वामिने नमः। आवाहयामि स्थापयामि पूजयामि। श्री अहोबल क्षेत्र लक्ष्मी नरसिंह स्वामिने नमः। आवाहयामि स्थापयामि पूजयामि। ओम श्री नवनरसिंह स्वामिने नमः। आवाहयामि स्थापयामि पूजयामि। ओम अथ कुलदेवताभ्यो नमः। आवाहयामि स्थापयामि पूजयामि। ओम श्री गुरुभ्यो नमः। आवाहयामि स्थापयामि पूजयामि। आवाहित देवताभ्यो नमः। ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं दर्भे। ओम राष्ट्रं धारयतां ध्रुवं सुप्रतिष्ठितम् अस्तु। ओम आवाहित देवताभ्यो नमः। षोडशोपचार पूजाराधनं च करिष्ये। ओम ध्यायामि ध्यानं समर्पयामि। आवाहयामि आसनं समर्पयामि। पादारविन्दयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे आचमनीयं समर्पयामि। ओम स्नानं शुद्धोदकस्नानं करिष्ये। ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वस्येशानः यदन्नेनातिरोहते एतावानस्य महिमा अतोऽज्जायागश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदयित् पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामतो शासनानशने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इध्म शरद्धविः सप्तास्यासन् परिधयः त्रिसप्त समिदः कृताः देवा यद्यज्ञं तन्वानाः अबद्धन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतं वृषदाज्यं पशुगुस्ताकश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः। ॐ ऋचः सामानि जज्ञिरे छन्दागुंसि यज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यददुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः उरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत। मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ संवर्तत पद्भ्यां भूमिर्दिश श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वान् अमृत इह भवते नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विधदद्रूपमेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवते नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे रीष्यते लक्ष्मीशपत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। आवाहितदेवताभ्यो नमः। स्नानं समर्पयामि। स्नानानन्तर पुनराचमनं समर्पयामि। ॐ युवं वस्त्राणि पीवसावसाथे युवोरच्छिद्रामन्तवो हसर्गाः अवा आतिरतमृतानि विश्वा ऋतेन मित्रा वरुणा सचेथे। वस्त्रं समर्पयामि। ॐ आभरणं समर्पयामि। गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीं ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियं। गन्धं समर्पयामि। अक्षतान् धवलाकारान् शालीतण्डुलमिश्रितान् अनंताय नमस्तुभ्यं अक्षताः प्रतिगृह्यताम्। अक्षतान् समर्पयामि। सुगन्धेनि सुपुष्पाणि माल्यानि विविधानि च सम्पादितानि रम्याणि पुष्पाणि प्रतिगृह्यताम्। पुष्पाणि समर्पयामि। आयने ते परायणे दूर्वारोहन्तु पुष्पिणीः हृदांश्च पुण्डरीकाणि समुद्रस्य ग्रहा इमे। ॐ पुष्पाणि समर्पयामि। अथ नाम पूजाराधनम् अथ कुङ्कुमार्चन पूजाराधनं च करिष्ये। ॐ श्री नारसिंहाय नमः, महासिंहाय नमः, दिव्यसिंहाय नमः, महाबलाय नमः, उग्रसिंहाय नमः, महादेवाय नमः, स्तंभजाय नमः, उग्रलोचनाय नमः, रौद्राय नमः, ॐ सर्वाद्भुताय नमः, श्रीमते नमः, ॐ योगानंदाय नमः, त्रिविक्रमाय नमः, ॐ गोलाहलाय नमः, ॐ चक्रिणे नमः, ॐ विजयाय नमः, ॐ जयवर्धनाय नमः, ॐ पञ्चनामाय नमः, ॐ परब्रह्मणे नमः, ॐ अघोराय नमः, ॐ घोरविक्रमाय नमः, ॐ ज्वलन्मुखाय नमः, ॐ ज्वालामालिने नमः, ॐ महाज्वालाय नमः, ॐ महाप्रभवे नमः, ॐ निटिलाक्षाय नमः, ॐ सहस्राक्षाय नमः, ॐ दुर्निरीक्षाय नमः, ॐ प्रतापनाय नमः, ॐ महादंष्ट्रायुधाय नमः, ॐ प्रज्ञाय नमः, ॐ चण्डकोपिने नमः, ॐ सदाशिवाय नमः, ॐ हिरण्यकशुध्वंसिने नमः, ॐ दैत्यदानवभञ्जनाय नमः, ॐ गुणभद्राय नमः, ॐ महाभद्राय नमः, ॐ बलप्रदाय नमः, ॐ सुभद्राय नमः, ॐ कराळाय नमः, ॐ विकराळाय नमः, ॐ विकर्त्रे नमः, ॐ सर्वकर्तृकाय नमः, ॐ शिंशुमाराय नमः, ॐ त्रिलोकात्मने नमः, ॐ ईशाय नमः, ॐ सर्वेश्वराय नमः, ॐ विभवे नमः, ॐ भैरवाडम्बराय नमः, ॐ दिव्याय नमः, ॐ अच्युताय नमः, ॐ कविमाधवाय नमः, ॐ अधोक्षजाय नमः, ॐ अक्षराय नमः, ॐ शर्वाय नमः, ॐ वनमालिने नमः, ॐ वरप्रदाय नमः, ॐ विश्वंभराय नमः, ॐ अद्भुताय नमः, ॐ भव्याय नमः, ॐ विष्णवे नमः, ॐ पुरुषोत्तमाय नमः, ॐ अनाघास्त्राय नमः, ॐ नखास्त्राय नमः, ॐ सूर्यज्योतिषे नमः, ॐ सुरेश्वराय नमः, ॐ सहस्रबाहवे नमः, ॐ सर्वज्ञाय नमः, ॐ सर्वसिद्धिप्रदायकाय नमः, ॐ वज्रदंष्ट्राय नमः, ॐ वज्रनखाय नमः, ॐ महानन्दाय नमः, ॐ परन्तपाय नमः, ॐ सर्वयन्त्रैकरूपाय नमः, ॐ सर्वयन्त्रविदारणाय नमः, ॐ सर्वतन्त्रात्मकाय नमः, ॐ अव्यक्ताय नमः, ओम सुव्यक्ताय नमः ओम भक्तवत्सलाय नमः ओम वैशाख शुक्लभूतोत्थाय नमः ओम शरणागतवत्सलाय नमः ओम उदारकीर्तये नमः ओम पुण्यात्मने नमः ओम महात्मने नमः ओम चण्डविक्रमाय नमः ओम वेदत्रय प्रपूज्याय नमः ओम भगवते नमः ओम परमेश्वराय नमः ओम श्रीवत्सांकाय नमः ओम श्रीनिवासाय नमः ओम जगद्व्यापिने नमः ओम जगन्मयाय नमः ओम जगत्पालाय नमः ओम जगन्नाथाय नमः ओम महाकायाय नमः ओम दुरूपभृते नमः ओम परमात्मने नमः ओम परंज्योतिषे नमः ओम निर्गुणाय नमः ओम नृकेसरिणे नमः ओम परतत्वाय नमः ओम परंधाम्ने नमः ओम सच्चिदानंद विग्रहाय नमः ओम लक्ष्मी नरसिंहाय नमः ओम सर्वात्मने नमः ओम धीराय नमः ओम प्रह्लादपालकाय नमः ओम श्री लक्ष्मी नरसिंहाय नमः कुंकुमार्चन पूजां समर्पयामि। ओम वनस्पते नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि अनंत युगधारिणे नमः। गन्धादिसकल आराधनैः स्वर्चितम् अस्तु। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपम् आघ्रापयामि। उद्दीप्य स्वजातवेदोपघ्नन्निररतिं मम पशुगुश्च मह्यमावह जीवनं च दिशो दिश दीपं दर्शयामि। नैवेद्यं पुरतो निधाय नैवेद्यार्थे पुरतस्थापित फलनैवेद्यं निवेदयामि स्वाहा। प्राणाय स्वाहा अपानाय स्वाहा अव्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा अकृपया प्रतिगृह्यताम्। मध्ये पानीयं समर्पयामि। समर्पित नैवेद्यं विसर्जयामि। मुखवासनार्थे ताम्बूलं निवेदयामि। पूजा संपूर्णार्थे सुवर्णपुष्प दक्षिणां समर्पयामि। ओम अथ मंगलनीराजनं करिष्ये। ओम विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् संबाहुभ्या नमति संपतत्रैर्द्या वा पृथिवे जनयन् देव एकः। कर्पूरमङ्गलनीराजनं समर्पयामि। देवता रक्षां शिरसा गृह्णामि। इंदिरारमण गोविंद गोविंद। ओम श्री लक्ष्मी नरसिंह स्वामी महाराज की जय। ओम अथ वज्रनखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम्। लक्ष्मी नरसिंहाय नमः। प्रार्थनां समर्पयामि। मया कृतयावच्छक्ति कलशस्थापन पूजाराधन कर्मणा श्री परमेश्वरः प्रीयताम्। ओम स्वस्ति। पूजा मध्ये स्वरवर्णमन्त्रान्तर लोपप्रायश्चितार्थं नामत्रय जपमहं करिष्ये। अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः विष्णवे नमः विष्णवे नमः विष्णवे नमः। स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेज आरोग्यं देहि मे पुरुषोत्तम। लक्ष्मी नरसिंहाय नमः। प्रसीद प्रसादान् देहि सुप्रसादः अस्तु। लक्ष्मी नरसिंहाय नमः। प्रसादं गृहीत्वा ओम मया कृत यावच्छक्ति पूजाराधन कर्मणा श्री परमेश्वरः प्रीयताम्। ओम श्री गणेशाय नमः। श्री गुरुभ्यो नमः। ओम अथ हवनं कर्तुं स्थलशुद्ध्यर्थं स्फ्याग्रेण स्थण्डिलोल्लेखनाख्यं कर्म करिष्ये। ओम उद्धन्यमानम् अस्या अमेद्यम् अपपापानं यजमानस्य हन्तु शिवानस्सन्तु प्रतिशश्च तस्रः शन्नो माता पृथिवे तोकसाता इति नवपदैः तन्नो देवीरविष्टय आपो भवन्तु वीतये शन्यो रविस्रवन्तु नः इत्यवोक्ष। ओम देवस्य त्वा सवितुः एश्विनो उर्बाहुभ्यां पूष्णो हस्ताभ्याम् ईशान्यादारभ्याम् ईशान्यपर्यन्तं स्थण्डिलं कृत्वा ओम ब्रह्मजज्ञानं प्रथमं पुरस्तात् विसेमतः सुरुचोवेन अवः स बुध्निया उपमा अस्य विष्ठा सतश्चयो निमसतश्विवः नाके सुपर्ण उपयत् पतन्तकुं हृदा वेनन्तो अभ्यचक्षत्वा हिरण्यपक्षं वरुणस्य द्वयमस्य योनौ शकुनं भुरण्यम् अप उपस्पृश्य ओम आप्याय स्वसमेतुते विश्वतः स्मृतिं भवावासङ्गते यो रुद्रो अग्नव्यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विसस्मै रुद्राय नमो अस्तु। अप उपस्पृश्य इदं विष्णुरुचक्रमे त्रेधा नितदेवतं समूढमस्य पागुं सुरे। इन्द्रं विश्वा अविवृदं समुद्रव्य च संग्रह रथेदं रथेनां वाजानागुं सत्पतिं शकलमीशान्या निधाय मुष्ट्या अद्भ्योक्ष्य नैऋत्यां दिशि निरस्य अप उपस्पृश्य विरलमुष्ठ्यास्तण्डिलमभ्युक्ष्य यथोक्तं समृद्धं विधूमं सुवर्णादिपात्रद्वयेन सम्पुटीकृतं पत्न्या श्रोत्रियागारा स्वगृहाद्वा आग्नेयां निहितमग्निम् ॐ देवस्य त्वा सवितुः प्रसवे एश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् अग्निं प्रतिष्ठापयामि इति आत्मायुगं पाणिभ्यां सण्डिले प्रतिष्ठाप्य तत् पात्रं साक्षतजलमासिच्य प्रोक्षितकाष्ठानि अग्नौ निक्षिप्य आचम्य प्राणानायम्य देशकालौ सङ्कीर्त्य भगवतो महापुरुषस्य विष्णोः विष्णोः विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीहरेः श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतखण्डे भारतवर्षे महामेरोः दक्षिणे पार्श्वे श्रीमद्गोदावर्याः दक्षिणे तीरे श्रीरामक्षेत्रे दण्डकारण्ये सह्यपर्वते शालिवाहनशकाब्दे अस्मिन् वर्तमानकालव्यवहारिके विश्वावसुनाम संवत्सरस्य ॐ उत्तरायणे ग्रीष्मऋतौ ज्येष्ठमासे ॐ शुक्ले पक्षे अद्य एकादश्यां तिथौ अद्य वासरः ॐ भार्गववासरयुक्तायां शुभवारतिथिनक्षत्रयोकर्ण एवं गुणविशेषण विशिष्टायां पुण्यायां पुण्यकाले महापुण्यशुभतिथौ पूर्वोच्चरितसङ्कल्पोक्तसम्पूर्ण शुभफलप्राप्त्यर्थं विशेषतः श्री लक्ष्मी नरसिंहस्वामी नवनरसिंहस्वामी संपूर्णानुग्रह कृपा कटाक्ष सिद्ध्यर्थं श्री अहोबल क्षेत्र नरसिंहस्वामी संपूर्णानुग्रह कृपा कटाक्ष सिद्ध्यर्थं ओम स्थिर आरोग्य भाग्य प्राप्त्यर्थं उद्योग व्यवहार कार्येषु दिने दिने अभिवृद्धि प्राप्त्यर्थं गृहे सुख शांति समृद्धि प्राप्त्यर्थं समस्त दुष्ट ग्रहचार दोष निःशेष परिहारार्थं स्थिर आरोग्य भाग्य प्राप्त्यर्थं ओम श्री लक्ष्मी नरसिंहस्वामी संपूर्ण अनुग्रह कृपा कटाक्ष सिद्ध्यर्थं लक्ष्मी नरसिंहस्वामी प्रीत्यर्थम ओम श्री नवनरसिंहस्वामी स्तोत्रमाहवनं तथा च ओम श्री अहोबल क्षेत्रस्य नरसिंहस्वामी अनुग्रह प्राप्त्यर्थम ओम नरसिंह मूलमंत्र हवनाख्यं कर्म करिष्ये। ओम संकल्पित होमः कर्म ओम आपूर्विकं तन्त्रं चतस्रसामिदेन्यः अग्निशोमावाज्यभागौ ओम नरसिंहस्वामी हवने वरदो नामाग्निः ओम बलवर्धनो नामाग्निः लक्ष्मी नरसिंहो देवता चरुर्हविः श्री लक्ष्मी नरसिंहस्वामिम् ओम प्रथमतः उग्रं वीरम् इति मन्त्रेण ओम समितो पायस आज्यद्रव्येण प्रत्येकं प्रत्येकम् ओम 28 संख्याकाहुतिभिर्यक्ष्ये तथा च ओम 28 संख्याकाहुतिभिर्यक्षे तथा च ओम वज्रनखाय विद्महे तीक्ष्णदग्ष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् इति मन्त्रेण ओम पूर्वोक्त समितपायस आज्यद्रव्येण ओम 28 संख्याकाहुतिभिर्यक्षे तथा च ओम लक्ष्मी नरसिंहस्वामी ओम नवनरसिंहस्वामी स्तोत्रेण ओम पूर्वोक्त पायस समित आज्यद्रव्येण ओम अष्टावर्तनेन यक्षे अग्निस्विष्टकृतो आज्यस्य मान्त्रवणक्यो देवताः एता अङ्गदेवताः प्रधानदेवताश्च ताः सर्वात्र सन्निहिताः सन्तो एवं साङ्गेन कर्मणा सद्यो यक्षे तदङ्गम् अन्वादानं करिष्ये। ओम भूः ओम भुवः ओम सुवः ओम जुष्टोदमुना अतिथिर्दुरोणे इमन्नो यज्ञोपयाः विद्वान् विश्वा अग्नेभियुजो विहत्य शत्रूयता माभरा भोजनानि इत्युपस्थाय प्रजलेन हस्तेन प्रदक्षिणक्रमेण ईशान्यादारभ्य ईशान्यपर्यन्तं त्रिः परिसमोह्य त्रिः परियुक्ष्य परिस्तृणाति। ओम देवस्य त्वा सवितुः प्रसवे एश्विनोर्बाहुभ्यां पूष्णोस्ताभ्यां पूर्वस्यां दिशि परिस्तृणामि। ओम भूर्भुवस्वः दक्षिणायां दिशि परिस्तृणामि। उद्वयं तमसस्पृपश्यन्तो ज्योतिरुत्रम देवं देवत्रा सूर्यमगन्म ज्योतिरुतं परिस्तृणामि। अग्न आयाह्वीतये गृणानो हव्यदातये निहोता सत्सि बर्हिषि परिस्तृणामि। पूर्वपश्चिम परिस्तृणयोः उपरि कुर्यात् उत्तरागस्तयोरधः पायसः। ओम उत्तरागस्तयोरधः अथ प्रोक्षणीपात्रम् उत्तानं कृत्वा तस्मिन् उदगग्रे पवित्रे निधाय क्षीरम्। ओम अप आनीय अंगुष्ठोपकनिष्ठिकाभ्यां पवित्रे उपसंगृह्य विच्छिद्य विच्छिद्य त्रिरुत्पूय अद्भिरेव अपस्त्रिः प्रोक्ष्य पात्राण्युत्तानानि कृत्वा त्रिसर्वाभिः प्रोक्ष्य। ओम देवस्य त्वा सवितुः प्रसवे एश्विनोर् बाहुभ्यां पूष्णो हस्ताभ्यां श्रीलक्ष्मीनरसिंहाय जुष्टं निर्वपामि। ओम देवस्य त्वा सवितुः एश्विनोर्बाहुभ्यां पूष्णोस्ताभ्यां श्रीलक्ष्मीनरसिंहाय जुष्टं निर्वपामि। ओम देवस्य त्वा सवितुः प्रसवे एश्विनोर्बाहुभ्यां पूष्णोस्ताभ्यां श्रीलक्ष्मीनरसिंहाय जुष्टं निर्वपामि। तूष्णीं चतुर्थम्। ओम देवस्य त्वा सवितुः प्रसवे एश्विनोर्बाहुभ्यां पूष्णोस्ताभ्यां लक्ष्मीनरसिंहाय ओम रुष्टं प्रोक्षामि प्रोक्षामि प्रोक्षामि। उत्तरत आसाद्य अथ आज्यम् इलीनमपि अग्नौ अधिश्रित्य उदीचोऽङ्गारान् परिस्तरणात् बहिः उदङ्निरोह्य देषु आज्यपात्रम् अधिश्रित्य ॐ अभिद्योतना कुशद्वयेन अभिद्योत्य अप उपस्पृश्य अङ्गुष्ठप्रमात्रं द्वे दर्भाग्रे प्रच्छिद्य प्रक्षाल्य आज्ये प्रत्यस्य पुनस्तेनैव कुशद्वयेन पुनरभिद्योत्य अन्येन कुशद्वयेन चरुणा सह आज्यं त्रिः पर्यग्नीकृत्वा आज्यपात्रं वर्त्म कुर्वन्नुदगुद्वास्य प्रत्योह्याङ्गारान् अथैनदाज्यमुदीचीनाग्राभ्यां पवित्राभ्याम् उत्तानाभ्यां पाणिभ्याम् अङ्गुष्ठमुष्टिकाभ्यां पुरस्तानीत्वा पश्चादानीय पुनः पवित्रे उद्धरति। एवं त्रिरुत्पूय तिस्रस्य पवित्रे अद्भ्यः अग्नावनुप्रहरति। अथ आत्मनो ग्रतो अथ दक्षिणहस्तेन स्रुवं दर्वीं मेक्षणं च गृहीत्वा सव्येन चतुरो दर्भांश्चादाय सहैवाग्नौ प्रतितप्य दक्षिणहस्ते तान् दर्भान् आवेष्ट्य तदग्रैः स्रुवाग्रमन्तरतः प्रागपवर्गं त्रिसमृज्य प्रत्यग्बिलन्य गृहीत्वा बाह्यतः प्रत्यगपवर्गं त्रिसमृजेत्। ततः प्रत्यग्दण्डं गृहीत्वा दर्भमूलैर्दण्डमदस्तात् प्रत्यगपवर्गम् उपरिष्टात् प्रागपवर्गं च त्रिस्त्रिसमृज्य अद्भ्यः अग्नावनुप्रहरति। अथ आत्मनो ग्रतो भुवं प्रोक्ष्य तत्र बर्हिः सन्नहनं प्रागुदगग्रं प्रसार्य तस्मिन् बर्हिस्तीर्त्वा आज्यस्थालीं निधाय तस्यां स्रुवं तदुत्तरतस्रुचं दर्वीं चरुस्थाल्यां मेक्षणं चेति निदधाते। ततस्रुवेण चरुमभिगार्य उदञ्चमुद्वास्य अग्न्याज्योर्मध्ये नीत्वा आज्यादिक्ष्णुबर्हिषा साध्य प्रतिष्ठितम् अभिगारयति। ॐ स्वाहा जुषस्वन समिधमग्ने अद्य शोचा बृहद्यजतं धूमं मृण्वन्न उपस्पृश दिव्यगुंसानस्तूपैः संरश्मिभिस्ततनः सूर्यस्य। ॐ अदितेनुमन्यस्व अनुमतेनुमन्यस्व सरस्वतेनुमन्यस्व देवसवितः प्रसुव। ॐ अग्नये नमः जातवेदसे नमः सहोजसे नमः अजिराप्रभवे नमः वैश्वानराय नमः नर्यापसे नमः पङ्क्तिराजसे नमः विसर्पिणे नमः मध्ये श्रीयज्ञेश्वराय नमः। अग्निं प्रज्वलितं वन्दे जातवेदं हुताशनं सुवर्णवर्णममलं समिद्धं विश्वतोमुखम् इति अग्निं प्रणम्य एकं द्वे त्रीणि चत्वारि समिधौ गणयित्वा अग्निमलङ्कृत्य इध्ममलङ्कृत्य स्वयम् अलङ्कृत्य इद्माग्रमध्यमूलान्यभिगार्य ॐ चत्वारि शृङ्गात्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरो रवीति महो देवो मर्त्यागुम् आविवेश। ॐ स्वाहा इति इद्मं मुत्वा प्रजापतिं मनसा ध्यात्वा अग्नय इदन्नवम। ॐ भू स्वाहा अग्नय इदन्नवम। ॐ भुवः स्वाहा वायव इदन्नवम। ॐ सुवः स्वाहा सूर्याय इदन्नवम। भूर्भुवः स्वाहा प्रजापतय इदन्नवम। अथ चरुत्सेकप्रायश्चित्तं करिष्ये। अग्नये स्वाहा अग्नये इदन्नवम। यमाय स्वाहा यमाय इदन्नवम। सोमाय स्वाहा सोमाय इदन्नवम। वरुणाय स्वाहा वरुणाय इदन्नवम। ॐ भू स्वाहा अग्नय इदन्नवम। ॐ भुवः स्वाहा वायव इदन्नवम। ॐ सुवः स्वाहा सूर्याय इदन्नवम। भूर्भुवः स्वाहा। प्रजापतय इदन्नवम आज्येन चुरुमाप्यायेते आप्याय स्वसमेतुते विश्वतवृण्यं भवावाजस्य सङ्गथे सन्ते पयागुंसे स्वयन्तु वाजा संवृष्णियान्यविमातुषाः आप्यायमानो अमृताय सोमदिविश्रवागुस्युत्तमानि विश्वद्वाभ्यामाप्याय ॐ यन्म आत्मनो मिन्द भूदग्निसत्पुरः अर्जातवेद विचर्षणि स्वाहा अग्नये जातवेदस्य विचर्षणे दन्नवम ॐ पुनरग्निश्चक्रुदात् पुरेन्द्रो बृहस्पते पुनर्मैषुना युवञ्चक्षुराथत्तमक्षो स्वाहा अग्नीन्द्र बृहस्पत्यश्वेभ्य इदन्नवम ॐ भूर्भुवस्सुरोम श्रीलक्ष्मीनरसिंहाय नमः। अत्रागच्छागच्छ आवाहयिष्ये भूर्भुवस्सुरं श्रीलक्ष्मीनरसिंहस्वामिम् आवाहयामि स्थापयामि पूजयामि। लक्ष्मीनरसिंहाय नमः। लं पृथिव्यात्मने नमः गन्धं कल्पयामि। हं आकाशात्मने नमः पुष्पं कल्पयामि। यं वायुवात्मने नमः धूपं कल्पयामि। रं तेजोमयात्मने नमः दीपं कल्पयामि। अं अमृतात्मने नमः नैवेद्यं कल्पयामि। पञ्चोपचार पूजां समर्पयामि। ॐ श्री लक्ष्मी नरसिंहाय नमः। ॐ पञ्चोपचार पूजां समर्पयामि। अथ हवने विनियोगः। स्रुवेण द्रव्यामुपस्तीर्य नीक्षणेन चुरुमालोड्य अंगुठमात्रं पूर्वार्धादवदाय अपरार्धादवद्यते अभिघारयते प्रत्यनक्ते पुरस्तास्रुवाहुतिं हुत्वा। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयो। वज्रनखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। श्रीलक्ष्मीनरसिंहाय इदन्नवम वरिष्ठास्रुवाहुतिं हुत्वा या या क्ष्मणदेवता ता सर्वात्र सन्निहिता सन्तु हूयमानद्रव्यं तत्तद्दैवत्यमस्तु। इदं न मम श्रीलक्ष्मीनरसिंहस्वामि प्रीत्यर्थे। ॐ अथ प्रधानहवने विनियोगः। ॐ लक्ष्मीनरसिंहाय नमः। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं मृतुमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं मृतुमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं मृतुमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं मृत्युमाम्यहं स्वाहा। श्री लक्ष्मी नरसिंहाय इदन्न मम लक्ष्मी नरसिंह स्वामी अनुग्रह प्राप्तिरस्तु। समिदम् ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। लक्ष्मी नरसिंहाय इदन्न मम। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। लक्ष्मी नरसिंहाय इदन्न मम। पायसम्। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। श्रीलक्ष्मी नरसिंहाय इदं नमः। समिद दूर्वा ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। श्रीलक्ष्मी नरसिंहाय इदं नमः। ओम अथ पायसद्रव्येण ओम आज्यद्रव्येण ओम नव नारसिंहमन्त्रेण हवने विनियोगः। ओम ज्वाहिरण्यस्तंभ संभूते प्रख्यात परमात्मने प्रह्लादार्तिमुषे ज्वाला नारसिंहाय मंगलम स्वाहा। गरुडाद्रिगुहा गेहे गजकुंड सरस्तटे हिरण्यस्ताण्वहंकार हारी सिंहाय मंगलम स्वाहा। ओम वार्जिता वारित भयैः वाणीपतिमुखैः सुरैः महीताय महोदार मालोलास्तु मंगलम स्वाहा। ओम वराह कुंडे मेदिनै वराहार्थप्रदायिने दंतलग्न हिरण्याक्ष दंष्ट्रसिंहाय मंगलम स्वाहा स्वाहा। ओम गोभूहिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीर रञ्जकाय सुमंगलम स्वाहा। ಭಟ್ರೆ ಎಂಟಾವರ್ತನ ಇದು। ओम भार्गवाख्या तपस्वीता भावना भावितात्मने अक्षय्य तीरतीरस्थ भार्गवायास्तु मंगलम। ಎಂಟು ಆವರ್ತನೆ ಇದ್ದು, ಎಂಟು ಆವರ್ತನೆ। ಓಂ ಚತುರಾನನ ಚತೋಬ್ಜ ಚಿತ್ರಭಾನುಸ್ವರೂಪಿಣೆ ವೇದಾದಿಗಹ್ವರಸ್ಥಾಯ ಯೋಗಾನಂದಾಯ ಮಂಗಲಂ ಸ್ವಾಹಾ। ಓಂ ಛತ್ರವಟನ ಹಾಹಾ ಹೂಹ್ವಾಕ್ಯ ಗಂಧರ್ವ ನೃತ್ಯಗೀತ ಹೃತಾತ್ಮನೆ ಭವಹಂತೋ ತಟಚ್ಛತ್ರ ವಟಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹಾ। ಓಂ ಭಾರದ್ವಾಜ ಮಹಾಯೋಗಿ ಮಹಾಪಾತಕಹಾರಿಣೆ ತಾಪನೀಯ ರಹಸ್ಯಾರ್ಥ ಪಾವನಾಯಾಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹಾ। ಓಂ ಹಿರಣ್ಯಸ್ತಂಭ ಸಂಭೂತೆ ಪ್ರಖ್ಯಾತ ಪರಮಾತ್ಮನೆ ಪ್ರಹ್ಲಾದಾರ್ತಿ ಮುಷೇ ಜ್ವಾಲಾ ನಾರಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹಾ। ಓಂ ಗರುಡಾದ್ರಿ ಮಹ ಗುಹಾಗೇಹೇ ಗಜಕುಂಡ ಸರಸ್ತಟೆ ಹಿರಣ್ಯಸ್ತಾಣ್ವಹಂಕಾರ ಹಾರೇ ಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹಾ। ಓಂ ವಾರ್ಜಿತಾವಾರಿತ ಭಯೈಃ ವಾಣೀಪತಿಮುಖೈಃ ಸುರೈಃ ಮಹೀತಾಯ ಮಹೋದಾರ लोलायस्तु मङ्गलं स्वाहा। ॐ वराहकुण्डे मेदिनै वराहार्थप्रदायिने दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मङ्गलं स्वाहा। ॐ गोभू हिरण्य निर्विण्ण गोबिलज्ञानदायिने प्रभञ्जन शुनासीर रञ्जकायास्तु मङ्गलं स्वाहा। ॐ भार्गव पावना भावितात्मने अक्षय्यतीरतीरस्था भार्गवायास्तु मङ्गलं स्वाहा। ॐ चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिगह्वरस्थाय योगानन्दाय मङ्गलं स्वाहा। ॐ हा हा हू ह्वाक्य गन्धर्व नृत्यगीत हृतात्मने भवहन्तु तटच्छत्र वटसिंहाय मङ्गलं स्वाहा। ॐ भारद्वाज महायोगे महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मङ्गलं स्वाहा। ॐ वसंभूते प्रख्यात परमात्मने प्रह्लादार्तिमुषे ज्वाला नारसिंहाय मङ्गलं स्वाहा। ॐ गरुडाद्रिगुहागेहे गजकुण्डसरस्तटे हिरण्यस्ताण्डहङ्कार हारिसिंहाय मङ्गलं स्वाहा। ॐ आलोल नरसिंह वाणीपतिमुखैः सुरैः महीताय महोदारा मालोलायस्तु मङ्गलं स्वाहा। ॐ वराहकुण्डे मेदिनै वराहार्थप्रदायिने दन्तलग्न क्षदंष्टसिंहाय मङ्गलं स्वाहा। ॐ गोभू हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीर रञ्जकायास्तु मङ्गलं स्वाहा। ॐ सीता भावना भावितात्मने अक्षय्यतीरतीरस्था भार्गवायास्तु मङ्गलं स्वाहा। ॐ चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिगह्वरस्थाय योगानन्दाय मङ्गलं स्वाहा। ॐ गन्धर्व नृत्यगीत हृतात्मने भवहन्तु तटच्छत्र मम स्वाहा। ॐ भारद्वाज महायोगी महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मङ्गलं स्वाहा। ॐ प्रह्लाहिरण्यस्तम्भ सम्भूते प्रख्यातार्थ मुषे ज्वाला नारसिंहाय मङ्गलं स्वाहा। ॐ गरुडाद्रिगुहागेहे गजकुण्डसरस्तटे हिरण्यस्पाण्डहङ्कार हारिसिंहाय मङ्गलं स्वाहा। ॐ आलोल हे वाणित शिवैः महीताय महोदारा मालोलायस्तु मङ्गलं स्वाहा। वराहकुण्डे मेदिनैः वराहार्थप्रदायिने दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मङ्गलं स्वाहा। ॐ गोभू हिरण्य निर्विण्ण गोबिलज्ञानदायिने प्रभञ्जन शुनासीर रञ्जकायास्तु मङ्गलं स्वाहा। भार्गवाख्य तपस्वीश भावना भावितात्मने अक्षय्यतीरतीरस्था भार्गवायास्तु मङ्गलं स्वाहा। ॐ चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिगह्वरस्थाय योगानन्दाय मङ्गलं स्वाहा। ॐ हा हा हू हाक्य गन्धर्व नृत्यगीतहृतात्मने भवहन्तु तटच्छत्र सिंहाय स्वाहा। ॐ भारद्वाज महायोगी महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मङ्गलं स्वाहा। ॐ प्रख्यात परमात्मने प्रह्लादार्तिमुषे ज्वाला नारसिंहाय मङ्गलं स्वाहा। ॐ हिरण्यगेहे गजकुण्डसरस्तटे हिरण्यस्पाण्डहङ्कार हारिसिंहाय मङ्गलं स्वाहा। ॐ आलोल महीताय महोदारा मालोलायस्तु मङ्गलं स्वाहा। वराहकुण्डे मेदिनै वराहार्थप्रदायिने दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मङ्गलं स्वाहा। ॐ गोभू हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीर रञ्जकायास्तु मङ्गलं स्वाहा। ॐ भार्गवाख्य तपस्वीश भावना भावितात्मने अक्षयतीरतीरस्था भार्गवायास्तु मङ्गलं स्वाहा। ॐ चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिगह्वरस्थाय गोदानन्दाय मङ्गलं स्वाहा। ॐ गन्धर्व नृत्यगीतहृतात्मने भवहन्तु तटच्छत्र वटसिंहाय मङ्गलं स्वाहा। ॐ भारद्वाज महायोगी महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मङ्गलं स्वाहा। 5 ಆವರ್ತನೆ ಆತು. ಓಂ ಹಿರಣ್ಯಸ್ತಂಭ ಸಂಭೂತಿ ಪ್ರಖ್ಯಾತ ಪರಮಾತ್ಮನೆ ಪ್ರಹ್ಲಾದಾರ್ತಿ ಮುಷೇ ಜ್ವಾಲಾ ನಾರಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಗರುಡಾದ್ರಿ ಗುಹಾಗೇಹೇ ಗಜಕುಂಡ ಸರಸ್ತಟೆ ಹಿರಣ್ಯಸ್ತಾಣ್ವಹಂಕಾರ ಹಾರಿಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ವಾರ್ಜಿತಾರ್ಥ ವಾಣೀಪತಿಮುಖೈ ಸುರೈಃ ಮಹೀತಾಯ ಮಹೋದಾರ ಮಾಲೋಲಾಯಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ವರಾಕುಂಡೇ ವೇದಿನೈಃ ವರಾಹಾರ್ಥ ಪ್ರದಾಯಿನೇ ದಂತಲಗ್ನ ಹಿರಣ್ಯಾಕ್ಷ ದೌಷ್ಟ್ರಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಗೋಭೂ ಹಿರಣ್ಯ ನಿರ್ವಿಣ್ಣ ಗೋಭಿಲಜ್ಞಾನದಾಯಿನೇ ಪ್ರಭಂಜನ ಶುನಾಸೀರ ರಂಜಕಾಯಾಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ಭಾರ್ಗವಾಖ್ಯ ತಪಸ್ವೀ ಚ ಭಾವನಾ ಭಾವಿತಾತ್ಮನೆ ಅಕ್ಷಯ್ಯ ತೀರ ತೀರಸ್ಥ ಭಾರ್ಗವಾಯಾಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಚತುರಾನನ ಚೇತೋಬ್ಜ ಚಿತ್ರಭಾನುಸ್ವರೂಪಿಣೆ ವೇದಾದ್ರಿಹಿರಣ್ಯಸ್ಥಾಯ ಯೋಗಾನಂದಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಹಾ ಹಾ ಹೂ ಹಾ ಗಂಧರ್ವ ನೃತ್ಯ ಗೀತ ಕೃತಾತ್ಮನೆ ಭವಹಂತು ತಟಚ್ಛತ್ರ ಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಭಾರದ್ವಾಜ ಮಹಾಯೋಗಿ ಮಹಾಪಾತಕ ಹಾರಿಣೆ ತಾಪನೀಯ ರಹಸ್ಯಾರ್ಥ ಪಾವನಾಯಾಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಸಂಭೂತೆ ಪ್ರಖ್ಯಾತ ಪರಮಾತ್ಮನೆ ಅತಿಮುಷೇ ಜ್ವಾಲಾ ನಾರಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಗರುಡಾದ್ರಿ ಗುಹಾಗೇಹೇ ಗಜಕುಂಡ ಸರಸ್ತಟೆ ಹಿರಣ್ಯಾಕಾರ ಹಾರಿ ಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ವಾರ್ಜಿತಾ ವಾರಿತ ಭಯೈಃ ವಾಣೀಪತಿಮುಖೈ ಸುರೈಃ ಮಹಿತಾಯ ಮಹೋದಾರ ಮಾದೋಲಾಯಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ವರಾಹ ಕುಂಡೇ ಮೇದಿನೈ ವರಾಹಾರ್ಥ ಪ್ರದಾಯಿನೆ ದಂತಲಗ್ನ ಹಿರಣ್ಯಾಕ್ಷ ದಂಷ್ಟ್ರಸಿಂಹಾಯ ಮಂಗಲಂ. ಓಂ ಗೋಭೂ ಹಿರಣ್ಯ ನಿರ್ವಿಣ್ಣ ಗೋಭಿಲಜ್ಞಾನದಾಯಿನೆ ಪ್ರಭಂಜನ ಶುನಾಸೀರ ರಂಜಕಾಯಾಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಭಾರ್ಗವಾಕ್ಯ ತಪಸ್ವೀಶ ಭಾವನಾ ಭಾವಿತಾತ್ಮನೆ ಅಕ್ಷಯ ತೀರ ತೀರಸ್ಥ ಭಾರ್ಗವಾಯಾಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಚತುರಾನನ ಚೇತೋಬ್ಜ ಚಿತ್ರಭಾನುಸ್ವರೂಪಿಣೆ ವೇದಾದ್ರಿ ಗಹ್ವರಸ್ಥಾಯ ಯೋಗಾನಂದಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಹಾ ಹಾ ಹೂ ಹಾ ಗಂಧರ್ವ ನೃತ್ಯ ಗೀತ ಹೃತಾತ್ಮನೆ ಭವಹಂತು ತಟಚ್ಛತ್ರ ವಟಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಭಾರದ್ವಾಜ ಮಹಾಯೋಗಿ ಮಹಾಪಾತಕ ಹಾರಿಣೆ ತಾಪನೀಯ ರಹಸ್ಯಾರ್ಥ ಪಾವನಾಯಾಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಸಂಭೂತೆ ಪ್ರಖ್ಯಾತ ಪರಮಾತ್ಮನೆ ಪ್ರಹ್ಲಾದಾರ್ತಿ ಮುಷೇ ಜ್ವಾಲಾ ನಾರಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಗರುಡಾದ್ರಿ ಗುಹಾಗೇಹೇ ಗಜಕುಂಡ ಸರಸ್ತಟೆ ಹಿರಣ್ಯಸ್ತಾಣ್ವಹಂಕಾರ ಹಾರಿಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಮಾಲೋ ವಾಣೀಪತಿಮುಖೈ ಸುರೈಃ ಮಹೀತಾಯ ಮಹೋದಾರ ಮಾಲೋಲಾಯಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ವರಾಹ ಕುಂಡೇ ಮೇದಿನೈ ವಾರಿದಾರ್ಥ ಪ್ರದಾಯಿನೆ ದಂತಲಗ್ನ ಹಿರಣ್ಯಾಕ್ಷ ದಂಷ್ಟ್ರಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಗೋಭೂ ಹಿರಣ್ಯ ನಿರ್ವಿಣ್ಣ ಗೋಭಿಲಜ್ಞಾನದಾಯಿನೆ ರಂಜಕಾಯಾಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ಭಾರ್ಗವಾಕ್ಯ ತಪಸ್ವೀ ಚ ಭಾವನಾ ಭಾವಿತಾತ್ಮನೆ ಅಕ್ಷಯ ತೀರ ತೀರಸ್ಥ ಭಾರ್ಗವಾಯಾಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಚತುರಾನುನ ಚೇತೋಬ್ಜ ಚಿತ್ರಭಾನುಸ್ವರೂಪಿಣೆ ವೇದಾದಿಪುರಸ್ಸಾಯ ಯೋಗಾನಂದಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಹಾ ಹಾ ಹೂ ಹ್ವಾಕ್ಯ ಗಂಧರ್ವ ನೃತ್ಯ ಗೀತ ಹೃತಾತ್ಮನೆ ಭವಹಂತು ತಟಚ್ಛತ್ರ ಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಭಾರದ್ವಾಜ ಮಹಾಯೋಗಿ ಮಹಾಪಾತಕ ಹಾರಿಣೆ ತಪನೀಯ ರಹಸ್ಯಾರ್ಥ ಪಾವನಾಯಾಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ನರಸಿಂಹಾಯ ಇದನ್ನ ಮಮ. ಓಂ ಅಥ ಸಮಿದ್ರವ್ಯೈಃ ಹವನೆ ವಿನಿಯೋಗಃ. ಓಂ ಓಂ ಹಿರಣ್ಯಸ್ತಂಭ ಸಂಭೂತೆ ಪ್ರಖ್ಯಾತ ಪರಮಾತ್ಮನೆ ಪ್ರಹ್ಲಾದಾರ್ತಿ ಮುಷೇ ಜ್ವಾಲಾ ನಾರಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಗರುಡಾದ್ರಿ ಗುಹಾಗೇಹೇ ಗಜಕುಂಡ ಸರಸ್ತಟೆ ಹಿರಣ್ಯಸ್ತಾಣ್ವಹಂಕಾರ ಹಾರಿಸಿಂಹಾಯ ಮಂಗಲಂ ಸ್ವಾಹ. ಓಂ ಹೇ ವಾಣೀಪತಿಮುಖೈ ಸುರೈಃ ಮಹಿತಾಯ ಮಹೋದಾರ ಮಾಲೋಲಾಯಸ್ತು ಮಂಗಲಂ ಸ್ವಾಹ. ವರಾಹ ಕುಂಡೇ ಮೇದಿನೈ ವರಾಹ. प्रदायिने दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मङ्गलं स्वाहा। ॐ गोभू हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन सुनासीर रञ्जकायास्तु मङ्गलं स्वाहा। ॐ भार्गवाक्य तपस्वीश भावना भावितात्मने अक्षयतीरतीरस्थ भार्गवायास्तु मङ्गलं स्वाहा। ॐ चतुरानन चेतोब्जा चित्रभानुस्वरूपिणे वेदादिहरास्ताय योगानन्दाय मङ्गलं स्वाहा। ॐ हा हा हू ह्वाक्य गन्धर्व नृत्यगीतहृतात्मने भवहन्तु तटच्छत्र वटसिंहाय मङ्गलं स्वाहा। ॐ भारद्वाज महायोगी महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मङ्गलं स्वाहा। ॐ हिरण्यस्तम्भ सम्भूति प्रख्यात परमात्मने प्रह्लादार्ति मुषे ज्वाला नारसिंहाय मङ्गलं स्वाहा। ॐ गरुडाद्रि गुहागेहे गजकुण्ड सरस्तटे हिरण्यसाण्वहङ्काराहारे सिंहाय मङ्गलं स्वाहा। ॐ वार्जितावारितभयैः वाणीपतिमुखैः सुरैः महीताय महोदारामालोलायस्तु मङ्गलं स्वाहा। ॐ वराहकुण्डे मेदिनै वराहार्थप्रदायिने दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मङ्गलं स्वाहा। ॐ गोभू हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीर रञ्जकायास्तु मङ्गलं स्वाहा। ॐ भार्गवाख्य तपस्वीश भावना भावितात्मने अक्षयतीरतीरस्थ भार्गवायास्तु मङ्गलं स्वाहा। ॐ चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिहरास्ताय स्वाहा। ॐ चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिहरास्ताय योगानन्दाय मङ्गलं स्वाहा। ॐ हा हा हू ह्वाक्य गन्धर्व नृत्यगीतहृतात्मने भवहन्तु तटच्छत्र सिंहाय मङ्गलं स्वाहा। ॐ भारद्वाज महायोगी यार्णे स्थापनीय रहस्यार्थ पावनायास्तु मङ्गलं स्वाहा। ॐ हिरण्यस्तम्भ सम्भूति प्रख्यात परमात्मने प्रह्लादार्ति मुषे ज्वाला नारसिंहाय मङ्गलं स्वाहा। ॐ गरुडाद्रि गुहागेहे गजकुण्ड सरस्तटे हिरण्यस्त्वाहङ्काराहारे सिंहाय मङ्गलं स्वाहा। वाणीपतिमुखैः सुरैः महीताय महोदारामालोलायस्तु मङ्गलं स्वाहा। ॐ वराहकुण्डे मेदिनै वराहार्थप्रदायिने दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मङ्गलं स्वाहा। ॐ गोभू हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीर रञ्जकायास्तु मङ्गलं स्वाहा। ॐ भार्गवाख्य तपस्वीश भावना भावितात्मने अक्षयतीरतीरस्थ भार्गवायास्तु मङ्गलं स्वाहा। ॐ चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदाद्रिहिरण्यपरास्थाय योगानन्दाय मङ्गलं स्वाहा। महाभूवाक्य गन्धर्व नृत्यगीतहृतात्मने भवहन्तु तटच्छत्र सिंहाय सिंहाय मङ्गलं स्वाहा। ॐ भारद्वाज महायोगी महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मङ्गलं स्वाहा। ಈಗ ಸರ್ ನಮ್ದು ಆಹುತಿ ಎಲ್ಲ ಮುಗೀತು. ಎಷ್ಟು ಜಾಸ್ತಿ ಆಯ್ತಾ ನಿಮಿಷ? ಸರಿ ಆಯ್ತಾ? ದ್ರವ್ಯಾಮುಪಸ್ಥೇರ್ಯ ಓಂ ಅಥ ಮೇಕ್ಷಣೇನ ಸಹ ಉತ್ತರಾರ್ಧಾತ್ ಬಿಲ್ವಫಲಪ್ರಮಾಣಂ ಸ್ವಿಷ್ಟಕೃತಮವದಾಯ ವಿರಭಿಗಾರ್ಯ ಮೇಕ್ಷಣೇನ ಸಹ ಅಂತಃಪರಿಧೌ ನಿಧಾಯ ಆಜ್ಜಾಹುತಿರುಪಜುಹೋತಿ. ಓಂ ಭೂಸ್ವಃ ಅಗ್ನಯದ ನೋಮ ಓಂ ಭುವಸ್ವಾಯ ನೋಮ ಸ್ವ ಸ್ವಾಹ ಅಸುರೇನ್ ಭೂರ್ಭುವಸ್ವ ಸ್ವಾಹ ಪ್ರಜಾಪತಯ ಇದನ್ನವಮ ಪುರಸ್ತಾ ಸ್ರುವಾಹುತಿಂ ಹುತ್ವಾ ಅಗ್ನಯೇ ಸ್ವಿಷ್ಟಕೃತೇ ಸ್ವಾಹ ಅಗ್ನಯೇ ಸ್ವಿಷ್ಟಕೃತ ಇದನ್ನವಮ ಉಪರಿಷ್ಟಾ ಸ್ರುವಾಹುತಿಂ ಹುತ್ವಾ ಮೇಕ್ಷಣಮಗ್ನೌ ಪ್ರಹೃತ್ಯ ಅಸ್ಮಿನ್ ಹೋಮಧ್ಯೆ ದ್ರವ್ಯಹವಿರ್ಮಂತ್ರ ಸಂಸ್ಕರಣ ನ್ಯೂನಾತ್ರಿಕ್ತ ಪ್ರಾಯಶ್ಚಿತ ಆಜ್ಜಾಹುತಿರ್ಹೋಷ್ಯೆ. ಓಂ ಮನೋ ಜ್ಯೋತಿರೋತಾಮಾಜ್ಯಂ ವಿಚ್ಛಿನ್ನಂ ಯಜ್ಞಗುಂ ಸಮಿಮಂ ದದಾತು ಯಾ ಇಷ್ಟಾ ಉಷಸೋ ನಿಮ್ರತಶ್ಚ ತಾ ಸಂದದಾಮಿ ಹವಿಷಾ. घृतेन स्वाहा। मनसे ज्योतिष इदन्नवम अयाश्चाग्ने सनविशस्तेष सत्यमितमया असे अयसा मनसा धृतो यसा हव्यमोहिषे यानो देहे भेषजग् स्वाहा। अग्नये अयस इदन्नवम ओम यदस्मिन् कर्मण्यन्तरगामन्तरतः कृतो वा अनयाहुत्या तच्छमयामि सर्वं तृप्यन्तु देवा आवृषन्त्वा हविषा घृतेन स्वाहा। देवेभ्य इदन्नवम ओम स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योऽरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु स्वाहा। तार्क्ष्यारिष्टमे बृहस्पतये इदन्नवम ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। सवित्र इदन्नवम यन्म आत्मनोमिन्द भूतग्रह अर्जातवेदा विचर्षणि स्वाहा। अग्नये जातवेदस्य विचर्षण इदन्नवम ओम पुनरग्निश्चक्षुदात्पुरेन्द्रो बृहस्पतिः पुनर्मेश्वना युवञ्चक्षुराथतमक्षो स्वाहा। अग्निन्द्रबृहस्पत्यश्विभ्य इदन्नवम भूस्वाहा अग्नये इदन्नवम भुवस्वाहा इदन्नवम सुवस्वाहा सुरं पूर्वस्व स्वाहा। प्रजापतय इदन्नवम ओम यदस्य कर्मणोत्यरीरिचं यद्वा न्यूनमिह कर्म अग्निष्टस्विष्टकृद्विद्वान् सर्वज्ञस्विष्टकुं सूतं करोतु मेघ्नये स्विष्टकृते सुहूत उत आहुतीनां कामानागुं समर्पयित्रे स्वाहा। अग्नये स्विष्टकृत इदन्नवम प्रागादिस्थितः परिस्तरण दर्भान् आदाय आज्यस्थाल्यां प्रस्तरवतो अग्र मध्य मूलान्यक्त्वा बर्हिरेकं पृथक् कृत्य अग्रादारभ्य मूलं प्राञ्चं दाहयन्नेव प्रास्येत्। ॐ तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वाहा। स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदये शञ्चतुष्पदये स्वाहा। सर्वप्रायशुतं करिष्ये ॐ भूर्भुवस्व स्वाहा। प्रजापतय इदन्नवम पूर्णाहुत्याङ्ग यज्ञेश्वर पूजां करिष्ये वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात्। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादारविन्दयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्नानं समर्पयामि स्नानानन्तर पुनराचमनं समर्पयामि वस्त्रं समर्पयामि आभरणं समर्पयामि गन्धं समर्पयामि अक्षतां समर्पयामि पुष्पाणि समर्पयामि नाम पूजाराधनं करिष्ये। अग्नये नमः जातवेदसे नमः सहोजसे नमः अजिराप्रभवे नमः वैश्वानराय नमः नर्यापसे नमः पङ्क्तिराधसे नमः विसर्पिणे नमः मध्ये श्रीयज्ञेश्वराय नमः। नाम पूजां समर्पयामि। अथ पूर्णाहुतिः। ಹೋಗೋಣ ಅನ್ಕೊಂಡು ಮೈಂಡ್ಸೆಟ್ಟಲ್ಲೇ ಇದ್ದಿದ್ದು. ನೀನು ಫೋನ್ ಎತ್ತಿದಲೆ ಫೋನ್ ಮಾಡಬೇಕು ಕೂತ್ಕೊಂಡಿದ್ದೆ, ನಾನೇನಂತ ಅನ್ಕೊಳ್ಳಿ. ಓಂ ಇದಂ ಫಲಂ ಮಯಾ ದೇವ ಸ್ಥಾಪಿತಂ ಪುರತಸ್ತವ ತೇನ ಮೇ ಸಫಲಾವಾಪ್ತಿರ್ಭವೇಜ್ಜನ್ಮನಿ ಜನ್ಮನಿ. ಓಂ ಅವತ್ತು ಬೆಳಿಗ್ಗೆ ಯಾ ಫಲಿನೀರ್ಯಾ ಅಫಲಾ ಅಪುಷ್ಪಾಯಾಶ್ಚ ಪುಷ್ಪಿಣೀಃ ಬೃಹಸ್ಪತಿ ಪ್ರಸೂತಾ ಸ್ಥಾನೋ ಮುಂಜಂತ್ವಗುಂಹಸ ಸ್ವಾಹಾ. ಓಂ ಊರ್ಧ್ವಾನಂ ದಿವೋ ಅರತಿಂ ಪೃಥಿವ್ಯಾ ವೈಶ್ವಾನರವೃತಾಯ ಜಾತಮಗ್ನಿಂ मासन्नापात्रं जनयन्त देवा स्वाहा। ऊर्ध्वाग्नय इदन्नवम ओम सप्तते अग्नय समिधः सप्तजिह्वा सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यन्ति सप्तयो नीरावृणस्वा घृतेन स्वाहा। अग्नये सप्तवत इदन्नवम ओम पुनस्वादित्या रुद्रावसवः पुनर्ब्रह्माणो सनिध यज्ञैः घृतेन त्वं तनुवो वर्धयस्व सत्या सन्तु यजमानस्य कामा स्वाहा। वसुनीथा इदन्नवम ओम वज्रनखा विद्महे तीक्ष्णतद्दृष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम यज्ञ यज्ञं गच्छ यज्ञपतिं गच्छ स्वां गच्छ स्वाहा युषते यज्ञो यज्ञपते सासु उक्तवाकसुवीर स्वाहा। देवा गातुवितो गातुं वित्त्वा गातुवितमनसस्पत इमन्नो देव देवेषु यज्ञग् स्वाहा वाच स्वाहा वातेधा स्वाहा। देवेभ्यो गातुविद्भ्यो यज्ञाय परमात्मन इदन्नवम ओम पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। मुहूर्तमस्तु भवन्तो ओ ब्रुवन्तो पूर्णाहुतिकालः मुहूर्तो अस्तु। ओम नमः पार्वतीपतये हर महादेव गोविंद गोविंद। श्री लक्ष्मी नरसिंह स्वामी महाराज की जय। महामंगल नीराजनं करिष्ये। ओम विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् नमति संपतत्रैर्द्या वा पृथिवी देव एकः। महामङ्गलनीराजनं समर्पयामि। देवता रक्षां शिरसा गृह्णामि। ॐ वज्रनखाय विद्महे तीक्ष्णदग्।